नमस्ते। वयम् इदानीं कुत्र स्मः? व्यञ्जनसन्धि। अद्य व्यञ्जनसन्धिः समाप्तः भवति। केवलं सन्धिद्वयम् अवशिष्टम्। अद्य वयं दृष्ट्वा समयः अस्ति चेत् विसर्गसन्धिमध्ये अपि किञ्चित् प्रवेशं कुर्मः। अत्र अद्य यवलोपसन्धि, पूर्वमेव वयं दृष्टवन्तः यान्तावान्तादेशसन्धिमध्ये शाकल्यस्य लोपः इति वयं दृष्टवन्तः। तत्र स्वरसन्धिमध्ये वयं दृष्टवन्तः अत्र आदेशः यान्तवान्त एचोयवायावः। अत्र अन्ये कार्यं शाकल्यस्य लोपः इति कारणात् यकारवकारयोः लोपः भवति इति अपि वयं दृष्टवन्तः। किन्तु अत्र यकारवकारलोपः कुत्र भवति? यकारवकारव्यञ्जनम्। अत्र व्यञ्जनसन्धिमध्ये अपि तस्य पाठः भवितव्यः, नो चेत् वयं चिन्तयामः स्वरसन्धिविषये इति। स्वरसन्धिविषये अपि अस्ति, अनन्तरम् अत्र व्यञ्जनसन्धिविषयः अपि अस्ति। केन कारणेन? आदेशः कः? यकारवकारयोः लोपः इति आदेशः भवति शाकल्यस्य, यकारवकारव्यञ्जनविषयः। अतः यत्र व्यञ्जनस्य आदेशः भवति चेत् तत्र व्यञ्जनसन्धि इति एव वक्तुं शक्नुमः। अतः व्यञ्जनसन्धिमध्ये अपि एव लोपविषये किञ्चित् पठित्वा अभ्यासं कृत्वा वयम् अग्रे गच्छामः। अत्र सूत्रद्वयम् अस्ति, एचोयवायावः वयं पूर्वमेव दृष्टवन्तः, अनन्तरं लोपशाकल्यस्य तदपि वयं दृष्टवन्तः। अत्र कः विषयः? पदान्ते विद्यमानस्य अकारपूर्वस्य आकारपूर्वस्य वा यकारस्य वकारस्य च स्वरे परे विकल्पेन लोपः भवति। लोपे कृते निमित्तस्य सद्भावे अपि स्वरसन्धिः न भवति। एचोयवायवसन्धिः किं वदति? पूर्वम् एच् ए ओ ऐ औ निमित्तं परे एकस्वर अचि परे भवति चेत् अत्र एच् ए स्थाने अयवायवः ए ऐ ओ औ अयि आयि अव् आव् इति आदेशाः भवन्ति। इदानीम् अत्र पश्यामः चेत् परे किम् अस्ति? परे स्वरः अस्ति। अनन्तरम् अयि आयि अव् आव् सर्वं यकारवकारयोः पूर्वं किम् अस्ति? अकारः अथवा आकारः अस्ति। यदा अकारः इति वदामः तदा अकार आकार ह्रस्व दीर्घ द्वयोः अपि ग्रहणमस्ति। अतः अत्र शाकलस्य सूत्रं किं वदति? अत्र वकारस्य अथवा यकारस्य पूर्वं निमित्तं किं? ह्रस्व अकारः अथवा दीर्घ अकारः एव, अन्य किमपि भवति चेत् अत्र लोपः न भवति। स्पष्टं? यकारवकारयोः पूर्वं ह्रस्व अकारः वा अथवा दीर्घ आकारः वा भवितव्यम्। ई ऊ भवति चेत् अत्र लोपशाकल्यस्य कार्यं न करोति। अनन्तरं द्वितीयनिमित्तं किं? परे किमपि स्वरः भवितव्यः, तदा विकल्पेन यकारस्य वा वकारस्य वा लोपः भवति। यकारवकार इति वदामः चेत् ई इति अर्थः। इदानीं किं भवति? एचो अयवायवः आ अस्ति, यकारः लोपः भवति, परे पुनः एकस्वरः अस्ति, एकस्वर पुनः एकस्वर अत्र पुनः सन्धिनिमित्तमस्ति, तथापि सन्धिः न करणीयः। केन कारणेन? एतत् कार्यं शाकल्यस्य लोपः कार्यं त्रिपादिमध्ये भवति। त्रिपादिमध्ये एककार्यं कृत्वा पुनः सपादसप्त आरम्भे प्रथमभागे सप्त अध्यायः अनन्तरम् अष्टाध्यायस्य प्रथमभागः सपादसप्ताध्यायीमध्ये कार्यं कर्तुम् अनुमतिः नास्ति। तत्र सपाद एकभागद्वयम् अस्ति, पूर्वभागे किमपि करोतु, कार्यं करोतु, उपरि गच्छतु, अधः गच्छतु, भिन्नभिन्नकार्याणि, तत्र अनुमतिः अस्ति। यदा त्रिपादिमध्ये प्रवेशः जातः तदनन्तरं कार्यं करोतु, पुनः अत्र अहं गत्वा
अत्र उक्तम् अस्ति अत्र गुण सन्धि अस्ति वृद्धि सन्धि अस्ति यण् सन्धि अस्ति इति कर्तुम् अनुमतिः नास्ति स्पष्टं अतः अत्र पुनः सन्धिनिमित्तमेव नास्ति वयम् अस्माकं स्तरे वयम् अवगच्छामः सन्धिनिमित्तम् अस्ति इति वस्तुतया व्याकरणरीत्या अत्र सन्धिनिमित्तमेव नास्ति केन कारणेन भवान् यदा त्रिपादिमध्ये प्रवेशं कृतवान् तदनन्तरं पुनः तत्र गत्वा सूत्रं कार्यं करोति इति कर्तुं न शक्नुमः यदा ब्लाङ्क् भवति इदानीं कम्प्यूटर् विषयं वदामः चेत् कदाचित् कम्प्यूटर् मध्ये पश्यामः एतद् ब्लाङ्क् एव दृश्यते अनुमतिः एव न ददाति तादृशविषयः सः कृतवान् किन्तु किमर्थं वयं सन्धिनिमित्तम् अस्ति चेदपि न करोति इति वदामः इत्युक्ते वयं प्रथमं सूत्रं न जानीमः अनन्तरं सूत्रं जानीमः चेदपि तद् त्रिपादिमध्ये अस्ति वा अथवा पूर्वभागे अस्ति वा इति अपि वयं न जानीमः अतः पुस्तकेषु वयं वदामः एतत् कृत्वा पुनः सन्धिकार्यं निमित्ते सति अपि न करोतु इति वदामः वस्तुतया व्याकरणरीत्या अत्र निमित्त अभावः अस्ति स्पष्टं यद् वयं पूर्वमेव वयं दृष्टवन्तः इदानीं किञ्चित् पठित्वा वयं गच्छामः अस्मिन् सन्धौ यकारवकारयोः लोपः भवति अतः एवलोपसन्धि इति नाम एवलोप यकारवकारलोपसन्धि इति नाम इदानीम् उदाहरणं भगवद्गीतामध्ये मोदिष्ये इति मोदिष्य इ ये एव निमित्तं परे इ एच् वाय वाय निमित्तं किं पूर्वम् एच् भवितव्यम् ए एक एच् अतः ए परे एकस्वर अतः ये स्थाने अयवायवः आदेशः ये स्थाने ऐ आदेशः अनन्तरम् इदानीं किं भवति यकार लोपः भवतु अथवा न भवतु लोपः न भवति चेत् एकरूपं मिलति मोदिश्च इति इ प्लस् इ भवति यकार इ भवति मोदिश्च इति तद् पक्षे अनन्तरं विकल्पपक्षे यकारस्य लोपः भवति यकारस्य लोपः भवति चेत् इ आ या भवति अतः तन्निमित्तम् अनन्तरम् इ अस्ति मोदिष्य इति भवति पुनः मोदिष्य इति आ इ गुणः कृत्वा न करणीयः मोदिष्य इति एव तिष्ठति मोदिष्य इति विकल्पे यकारस्य लोपः प्रकृतिभावः प्रकृतिभावः इत्युक्ते यथा तिष्ठति तथा भवतु इत्येव प्रकृतिभावस्य अर्थः मोदिष्य इति यतः रूपद्वयं मिलति मोदिष्य इति किन्तु अस्माकम् अत्र पाठः द्वितीयः एव केन कारणेन अत्र वयं किं पठामः लोपसन्धिविषये पठामः इति कारणात् द्वितीयविषये अस्माकं फोकस् भवतु किन्तु रूपद्वयम् अस्ति इति अस्माकं ज्ञानम् आवश्यकम् अतः एव भगवद्गीता अनन्तरं संक्षेपरामायणमध्ये राजपादौ उपस्पृशन् राजपाद् औ उपस्पृशन् औ आव् उपस्पृशन् इदानीं पक्षे आ उपस्पृशन् राजपादा उपस्पृशन् भवति इव् आ भवति पादा उपस्पृशन् पक्षे विकल्पे किं भवति विकल्पे वकारस्य लोपः भवति वकारस्य लोपे कृते किं भवति विकल्परूपम् अत्र कुत्र लिखितं वा न लिखितं वा राजपादा उपस्पृशन् अत्र लिखितमस्ति राजपादा उपस्पृशन् इद् आ अभवत् इदानीं वकारस्य लोपः जातः अतः राजपादा अनन्तरम् उपस्पृशन् राजपादा उपस्पृशन् पुनः अत्र कार्यं किमपि सन्धिकार्यं न भवति स्पष्टम् इदानीं श्लोकं पठामः यद् मनुस्मृतिः एव अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि सम्प्रबन्ध आयुर्विद्या यशोबलम् एकवारं पारायणरीत्या पठामः वा अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि सम्प्रबर्धन्त आयुर्विद्या यशोबलम् अत्र
సంప్రవర్ధంతి వర్ధంతే వర్ధతే వర్ధేతే వర్ధంతే ఏ కారక అత్ర లోపక జాత ఏ అయ్యి అనంతరం ఎకార లోప వర్ధంత భగవద్గీత మధ్యే మనుస్మృతి మనుస్మృతి మనుకి వదతి అభివాదనశీలస్య ఛాత్ర భవతు అథవా యువక భవతు జ్యేష్ఠ కోపి భవతు అభివాదనశీలస్య ఇతితే వినయభావం యః ప్రకటయతి సః అభివాదనశీలస్య వృద్ధోపసేవినః వృద్ధానాం సేవాం కరోతి అర్థః యః కోపి భవతి చేత్ జ్యేష్ఠానాం సేవనం యః కరోతి చేత్ తస్య చతుర్విధ ఉత్తమ కార్యాణి భవంతి వర్ధంతే కిం చత్వారి వర్ధనే ఏకం ఆయుః తస్య ఆయువర్ధనం భవతి జ్యేష్ఠానాం సేవనం కుర్మః చేత్ వృద్ధసేవన కారణేన అస్మాకం ఆయువర్ధనం భవతి విద్యావర్ధనం భవతి యశః కీర్తి కీర్తివర్ధనం భవతి బలవర్ధనం భవతి ఇది చత్వారి ఉత్తమ గుణాన్ వయం ప్రాప్తుం శక్నుమః అంశాన్ వయం ప్రాప్తుం శక్నుమః అస్తు అత్ర అస్మాకం కార్యం ఆగచ్చ మాత ఆగచ్చ అత్ర సంధి విషయ పశ్యామః చేత్ సంప్రవర్ధంత ఆయు విద్యా యశోబలం అత్ర వర్ధంత అస్తి కిల అత్ర ఏవ పశ్యామః చేత్ వర్ధంతే అనంతరం ఆయు విద్యా యశోబలం వర్ధంతే అనంతరం ఏ అయ్యి పరే ఆ అస్తి పరే పూర్వం ఏ అస్తి పరే స్వరగ నాస్తి చేత్ అత్ర ఏచు ఆయ కార్యం న కరోతి సర్వదా ఏక స్థాని అనంతరం నిమిత్తం పూర్వనిమిత్తం పరనిమిత్తం సర్వం ద్రష్టవ్యం తదనంతరమేవ ఆదేశ నిమిత్త అభావే ఆదేశ నవతి అత్ర ఆగచ్చతు అనంతరం యకారస్య పక్షే యకారస్య లోప నభవతి చేత్ సంప్రవర్ధంతాయు విద్యా యశోబలం ఇది భవతి యదా లోపః భవతి చేత్ కించిత్ అగచ్చతు స్థలమస్తి సర్వేషాం సుఖేన ఉపవిశంతు అనంతరం అత్ర యకారస్య లోపః భవతి చేత్ కిం భవతి సంప్రవర్ధంత ఆయువిద్యా యశోబలం సామాన్యతయా శ్లోకేషు వయం పశ్యామః చేత్ యకారస్య లోపః సర్వదా భవతి కింతు వకారస్య లోపమేవ న కుర్వన్ కేన కారణేన న జానామి ఇతర యకార వకారయో లోపః ఇతి యదా యద్యపి అస్తి కింతు నిత్యం తే యకారస్య లోపం కుర్వంతి ఏవ కింతు వకారస్య లోపమేవ న కుర్వంతి శ్లోకేషు అతగ ఇతర ఇతర శ్లోకతః వయం స్వీకుర్మః చేత్ అత్ర యకార లోప ఏవ ఉదాహరణం మిలతి వకార లోప ఉదాహరణమేవ న మిలతి అపి ఏవ లోప సంధి విషయే ఏచో అయవాయవ సంధి పాఠే అపి వయం పఠితవంతః అన్య ఏకం ఏషామా ఏషామత్తే కాంక్షితం నో రాజ్యం భోగాః సుఖాని చ ఇమే వస్తితా యుద్ధే కాంత్యక్త్వా ధనాని చ అత్ర ఏకవారం పారాయణ రీత్యా పఠామో వా ఏషామత్తే కాంక్షితం నో రాజ్యం భోగాః సుఖాని చ పూర్వం మేము దృష్టవంతా కిల శ్లోకం ఇదానీమే పశ్యామ కిల అస్తు అత్ర అర్జున వదతి అర్జున ఇదనీ సేనయోర్ మధ్యే రథం స్థాపితవాన్ కృష్ణ సస్య ప్రార్థనా ఆసీత్ సేనయోర్ ఉభయోర్ మధ్యే మమ రథం స్థాపయ ఇది స్థాపితవాన్ అత్ర పశ్యతి తత్ర పశ్యతి సర్వత్ర పశ్యతి అర్జున దృష్ట్వా కిం అత్ర పౌత్రాః పుత్రాః అనంతరం బంధుజనాః మాతులః పితామహ మాతామహ ఆచార్యాః ఏ సర్వే సంతి మిత్రాణి అత సహ కిం వదతి అర్జున కృష్ణం ప్రతి వదతి
ஏஷாம் அர்த்தே காங்க்ஷிதம் நோ மீன்ஸ் அஸ்மாக்கம் நக அஸ்மத் சப்தசிய நக ஏவாத்த சந்திகரந்தோம் அபோத் அஸ்மாக்கம் ராஜ்யம் போகாக சுகானி ச யானி கிமர்த்தம் அத்திர யுத்தம் வயம் குர்மஹ பகு பிரஷ்னம் பிருச்சதி அர்ஜுன கிருஷ்ணம் பிரதி ஏ ஏ அஸ்மாக்கம் பந்துஜனானாம் சுகாய அனந்தரம் பௌத்ராணாம் புத்ராணாம் மாதுளானாம் பந்து சர்வேஷாம் சுகாய ஏவே சர்வம் ராஜ்யம் அனந்தரம் போகாக பின்ன பின்ன போகாக ஏ சர் சுகானி ச சுகம் சுகே சுகானி கேஷாம் அர்த்தே காங்க்ஷிதம் காங்க்ஷிதம் இத்தே காங்க்ஷா இது இச்சா யுத்தஸ்ய காரணம் இச்சா கீதிஷ கீதிஷி இச்சா அத்த அஸ்மாக்கம் பந்துஜனாக சர்வே குடும்பஜனாக சர்வே சுகினோ பவந்து கிந்து அத்த கிம் அஸ்தி தே ஏ சர்வே மம பிதாமஹ மாதாமஹ ஆச்சாரியஹ சர்வே இமே அவஸ்திதாஹ அத்ர சந்தி இதானிம் உபஸ்திதாஹ குத்ர யுத்தே கிம் கிருத்வா சர்வ தனானி தியக்த்வா பிராயஷஹ இத பிராணான் தியக்த்வா இதானிம் பிராணஹ அஸ்தி யுத்தம் பவதி பிராயஷஹ பிராணஹ விகச்சதி இதானிம் தாதிருஷ ஸ்திதி அஸ்தி தேஷாம் கிருதே தன நிமித்தம் அனந்தரம் போக நிமித்தம் ஏ சர்வம் ராஜ்ய நிமித்தம் வயம் யுத்தம் குர்மஹ யுத்தாத் பரே ராஜ்யம் போக்தும் அஸ்மாகம் ஏ ஜனாஹ நாயேவ பவந்தி கிமர்த்தம் யுத்தம் பகு வாதம் கரோத் கிமர்த்தம் யுத்தம் ததேவ அத்ர அவகச்சதி வா அத தே இமே அத்ரதா இது தே இமே அவஸ்திதாஹ யுத்தே பிராணான் தியக்த்வா பிராணான் தது வயம் திருஷ்டவந்தஹ நகாரஸ்ய ஸ்தானே சகார ஆதேசஹ அனந்தரம் அனுஸ்வார ஆகமஹ ஏ சர்வம் கிமபி ஏக ஸ்லோகம் படது பின்ன பின்ன சந்தி விஷயாக சந்தி அத்ர வயம் ஞாத்தும் சக்னுமஹ அஸ்மாகம் புனஸ்மரணம் பவதி அஸ்து தத்வவித்து மகாபாகோ குணகர்ம விபாகயோஹ குணா குணேஷு வர்த்தந்த இதி மத்வா ந சஜ்ஜதே ஏகவாரம் பாராயணம் குருமா தத்வவித்து மகாபாகோ குணகர்ம விபாகயோ குணா குணேஷு வர்த்தந்த இதி மத்வா ந சஜ்ஜதே தத்வவித்து யதாவத்து யத் அஸ்தி சக யஹ ஜானாதி சக தத்வவித் வேதவித் சாஸ்திரவித் தாஷம் தத்துவவித் யதார்த்தம் யக ஜானாதி ச தத்துவவித் ஏ மகாபாக பாகோ மகாபாக பாக சந்திக்காரணாத் மகா அதுவா மகாபாகு மகாபாகோ நிமித் சம்போதனம் ஏ மகாபாகோ இதனி கக வதத்தி ஸ்ரீகிருஷ்ண அர்ஜுனஸ்ய கிருதே சம்போதனம் கரோதி மகாபாகோ மகாபாகோ அத்ர கிருஷ்ணன் கிம் வதத்தி இத்தே எக மனுஷ்யஹ அஸ்தி சேத் தஸ்ய பஞ்ச கர்மேந்திரியாணி பஞ்ச ஞானேந்திரியாணி தச அனந்தரம் மனஹ புத்தி த்வாதச பவதி த்வாதச குணாஹ ஏ சர்வம் இந்திரியாணி அனந்தரம் மனஹ புத்தி அத்ர குணமத்யே யோஜயதி பகவான் ஸ்ரீகிருஷ்ணஹ அனந்தரம் குணேஷு தத்ர கிம் பவதி இத்தே இதானிம் நேத்திரம் அஸ்தி நேத்திரம் ஏக இந்திரியம் ஏக குணஹ தஸ்ய அந்ய க்ரியா கா தர்சனம் அத குணேஷு மத்யே க்ரியாயாம் யோஜனா நேத்திரம் தஸ்ய நேத்திரம் ஏக குணஹ தஸ்ய க்ரியா தர்சனம் கர்ணஹ ஏக குணஹ தஸ்ய க்ரியா ஸ்ரவணம் நாசிகா ஏக குணஹ அதுவா இந்திரியம் தஸ்ய க்ரியா ஜிக்ரணம் அனந்தரம் ஹஸ்தஹ தஸ்ய ஏக
गुणः एव कर्मेण तस्य क्रिया स्वीकरणम् अथवा दानं पादः गमनम् आगमनम् इति एकैकस्य इन्द्रियस्य एकः गुणः अस्ति अस्य क्रिया अपि अस्ति इदानीं भगवान् श्रीकृष्णः अनन्तरम् अथ आत्मा अपि अस्ति अस्माकं शरीरे आत्मा अपि अस्ति सामान्यतया किं भवति अतः अत्र दृक् दृश्य एक वयम् अज्ञानकारणेन आरोपणं कुर्मः दृक् दृश्यमध्ये भेदः अस्ति दृक् इत्युक्ते दृष्टा अस्माकं हृदये विद्यमान आत्मा अनन्तरं दृश्यम् इत्युक्ते सर्वम् अनित्यं जटवस्तु सर्वम् अत्र एकं नित्यवस्तु अस्ति अस्माकं शरीरे अनन्तरम् अस्माकं शरीरे एव जडवस्तु अस्ति सः जडवस्तु अपि बुद्धिः मनः सर्वं जडवस्तुमध्ये आनयति केन कारणेन इत्युक्ते ते अनित्यं यद्यत् अनित्यं सर्वं जडं यत् नित्यं तदेव दृक् अन्यसर्वं दृश्यम् अतः सः वदति अज्ञानकारणेन वयम् आरोपणं कुर्मः एकस्य उपरि अन्यस्य आरोपणं कुर्मः यदा दुःखं भवति वयं चिन्तयामः अहम् आत्मा दुःखम् अनुभवति इति यदा सुखम् अनुभवामः तदा वयं चिन्तयामः अहं सुखम् अहम् इत्युक्ते अहं न अहम् एकः साक्षी एव सुख अनुभवः कुत्र भवति अत्र जडगुणगुणेषु भवति अत्र पश्यामि सुखम् अथवा दुःखं किमपि भवतु यत्किमपि कार्यम् एकः गुणः अनन्तरं गुणक्रिया द्वयमपि मयि न सम्भवति अहम् आत्मा अहं केवलम् एकः साक्षी यदा सूर्यः अस्ति अनन्तरम् अत्र कार्याणि चलन्ति तेन कारणेन किमपि तस्य सम्बन्धः अस्ति वा सम्बन्धः नास्ति अत्र कार्याणि चलन्ति किन्तु सः एव केवलम् एकः साक्षी तादृशम् अत्र यद्यपि अस्माकं शरीरे एव अस्माकम् आत्मा वर्तते तथापि साक्षीभूतः अस्ति स्वयं किमपि न अनुभवति यत् यः जानाति सः तत्त्ववित् अतः अज्ञानतः बहिः आगन्तव्यं चेत् भगवान् श्रीकृष्णः किं वदति प्रथमम् अस्माकं विषये चिन्तयतु अस्माकं विषये शरीरे एकं जटवस्तु अपि अस्ति एकं नित्यवस्तु परमात्मा जीवात्मा अपि अस्ति अनन्तरम् अस्माकं सुखं दुःखं श्रवणं दर्शनम् एतत् सर्वं जिग्रणं सर्वं कुत्र वर्तन्ते इत्युक्ते गुणेषु वर्तन्ते तेषां गोचरे एव भवति नेत्रम् अनन्तरं दृश्यं द्वयोः कार्यं मम आत्मनः कार्यं नास्ति श्रवणम् अनन्तरं कर्ण एकं कार्यं क्रिया अनन्तरम् एकम् इन्द्रियं तेषां गोचरे एव कार्यं चलति तत्र मम कार्यं किमपि नास्ति अहं साक्षीभूतः इति यदा वयम् अवगच्छामः तदनन्तरम् आनन्दमयं भवति सुखं भवति यावत्पर्यन्तं तत्र चक्रे वयं पतामः जीवनं दुःखमयं भवति दुःखमयं भवति इति भगवान् श्रीकृष्णस्य अत्र बोधनं अत्र अस्माकं कार्यं वर्तन्ते इति वर्तन्ते इति अस्तु काङ्क्षन्तकर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्म च पारायणं कुर्मः वा काङ्क्षन्तकर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्म च अत्र भगवान् श्रीकृष्णः एव वदति जनाः किं कुर्वन्ति किमपि इच्छन्ति काङ्क्षन्तः जनाः इच्छन्तः जनाः गृहम् आवश्यकम् अन्यद्धनम् आवश्यकं विद्या भवतु पत्नी भवतु पतिः भवतु
पुत्रः पौत्रः किमपि भवतु सर्वदा कार्यानं भवतु कीर्तिः भवतु किमपि सर्वदा इच्छन्तः सन्ति अतः वयं किं कुरु ते किं कुर्वन्ति यज्ञं कुर्वन्ति अथवा प्रार्थनां कुर्वन्ति कुत्र प्रार्थना देवस्य कृते अत्र देवताः देवता श्रीलिङ्गपदं देवता श्रीलिङ्गपदं देवः देवस्य कृते देवानां कृते यजन्ते कार्यं यज्ञं कुर्वन्ति इति प्रार्थयन्ते कर्मणां सिद्धिं कर्मणां सिद्धिम् इत्युक्ते इदानीम् एकं भवननिर्माणकार्यं चलति नाम तद् सम्यक् भवतु मध्ये न पतेत् अनन्तरं पूर्णं भवतु मध्ये स्थगितं न भवतु एतत् कर्मणां सिद्धिं यदा फलप्राप्तिः किमपि एकं कर्म कार्यस्य फलप्राप्तिः सम्यक् भवतु पूरितं भवतु इति अत्र ह्य अत्र तादृशजनाः ये इच्छन्ति ते किं कुर्वन्ति प्रार्थनां कुर्वन्ति किल पूजां कुर्वन्ति उत्तमविषयः भगवान् श्रीकृष्णः किं वदति क्षिप्रं इमानुषे लोके सिद्धिर्भवति कर्मजा क्षिप्रं शीघ्रमेव अनुग्रहप्राप्तिः मिलति यदा किमपि इच्छा अस्ति धनप्राप्तिः उद्योगप्राप्तिः गृहप्राप्तिः अथवा पुत्रप्राप्तिः पौत्रप्राप्तिः पुत्रीप्राप्तिः किमपि प्राप्तिः भवतु तन्निमित्तं यज्ञं करोति इति ते प्रार्थनां करोति पूजां करोति तदा श्रीकृष्णः किं वदति निश्चयेन क्षिप्रं मानुषे लोके एतस्मिन् लोके सिद्धिः भवति कर्मजनितकार्याणि अत्र जा इत्युक्ते जन् कर्मजनितकार्याणां सिद्धिः अत्र शीघ्रं भवति अस्तु इदानीम् एकः लघु बालकः चाकलेहम् आवश्यकम् इति मातरं प्रार्थयति चेत् माता किं करोति ददाति एव किल शीघ्रं ददाति तादृशम् अस्माकं यद्यत् प्रार्थना अस्ति तन्निमित्तं वयं देवानां इन्द्रः भवतु शिवः भवतु विष्णुः भवतु देवतानां पुरतः वयं प्रार्थनां कुर्मः चेत् एतस्मिन् लोके शीघ्रं फलसिद्धिः भवति अत्र विषयः अस्ति एतस्मिन् लोके एव सर्वं साध्यम् इति अग्रे अग्रे वदति अत्र पुण्य आर्जनं वा पाप आर्जनं वा कुत्र वयं कर्तुं शक्नुमः स्वर्गे वा स्वर्गे किमपि कर्तुं न शक्नोति अत्र एव अतः एव कर्मभूमिः किमपि आवश्यकं चेत् कर्मभूमौ कार्यं करोतु तस्य फलप्राप्तिः एव स्वर्गप्राप्तिः अतः स्वर्गप्राप्तिनिमित्तं कार्यं कुत्र करणीयं भूमौ अनन्तरम् इदानीं ज्वरः अस्ति किमपि एकः रोगः अस्ति रोगनिवारणार्थं कुत्र वयं कार्यं कुर्मः यत्र चिकित्सालयः अस्ति तत्र एव अतः हिमालये किमपि चिकित्सालयः तत्र एक उपरि शिखरि उपरि शिखरस्य उपरि स्थित्वा किमपि कर्तुं शक्नुमः वा यद्यपि कैलासः कार्यं यत्र भवति तत्र करोतु इति अत्र एक सूचना अस्ति अतः भगवान् श्रीकृष्णः वदति भवान् स्वर्गम् इच्छति चेत् अपि अथवा मोक्षम् इच्छति चेत् अपि किमपि इच्छतु अथवा किमपि न इच्छतु कार्यम् अत्र एव भवितुम् अर्हति अन्यत्र कार्यं न भवति इति एक अथवा मानुषे लोके सिद्धिः भवति कर्मजनित इदृश अत्र कर्मभूमिः इति कारणात् कर्मजनितकार्येषु शीघ्रमेव क्षिप्रम् इत्युक्ते शीघ्रं सिद्धिः भवति इति भगवान् श्रीकृष्णः वदति स्पष्टम् एकनिमिषः अत्र वा यजन्ते इह यजन्ते इह एतदेव यजन्ते इह अत्र लोपः यजन्ते
यन्ते ह्य अत्र यजन्त ह्य लोपः जातः एव लोपः सन्ति किल उत्तममेव अनुशील अनन्तरम् अत्र अभ्यासं कुर्मः साधो अत्र अत्र इदानीं वयं यवलोपसन्धि पठामः अतः अस्माकम् उत्तरं यवलोपसन्धिदृष्ट्या भवतु पक्ष विकल्पपक्षे न भवतु अथवा पक्षे न भवतु विकल्पपक्षे भवतु साधो अत्र किं भवति इदानीं साध्यत्र वा लोपः भवति किं भवति साधु अत्र वा साध साध अत्र साध अत्र बहु एकः लघुविषयः अस्ति यदा ओ अथवा ये भवति चेत् पूर्वम् अकारः एव भवति अयि अव् भवति चेत् पूर्वम् आकारः भवति अतः नेत्रे निमील्य वक्तुं शक्नुमः उन्मील्य निमील्य वक्तुं शक्नुमः साधो ओ अतः साध साधौ साधा तावदेव स्पष्टं साधु अत्र अत्र साध अत्र उदारौ नरा उदारौ अमुत्वान् किल वृद्धिः भवति चेत् आ गुणः भवति चेत् आ तावदेव पूर्वम् ओ एक गुणाक्षरं गुणाक्षरं भवति चेत् अत्र आ अपि एक गुणाक्षरम् आ एव भवति औ अय् भवति चेत् वृद्धि अक्षरम् आ एक वृद्धि अक्षरम् अतः आ भवति तादृशं वयम् अवगन्तुं शक्नुमः बहु सुलभं कौ आगतौ का आगतौ औ विद्धि का आ का आगतौ कस्मै इदं कस्मा कस्मा इदम् अये आयि कस्मा इदम् इदानीं कस्मै इदं कस्मा इदं वक्तुं शक्नुमः कस्मा इदम् अत्र अस्ति चेत् कस्मै इदम् अस्माभिः करणीयं कस्मा इदम् इति दत्तं चेत् श्लोकेषु कस्मै इति इदम् इति अस्माभिः अवगन्तव्यं तत्र एव चिन्तनीयः विषयः अत्र तु वयं कुर्मः एचो अयव अयव ए अयि लोक सोपानतः स्टेप् वन् स्टेप् टु स्टेप् त्री किन्तु भिन्नरीत्या यदा पदं दद्मः चेत् तत्रापि कार्यं भवतु हरे एहि हर एहि हर एहि पात्र ओदनम् एता आह्वय एता आह्वय पूजाया अयि वृद्धि अतः आ पूजाया आगता सूनो आगच्छ सून सून आगच्छ गतौ इमौ कदाचित् प्रश्नपत्रेषु एकं ट्रिक् प्रश्नं पृच्छति किल अतः एकं दत्तवान् अत्र लोपः नास्ति तदापि लोप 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 चिन्तयित्वा कुत्र कुत्र गच्छन्ति जनाः अतः बहु गतौ इमौ गतौ इमौ अत्र लोपः न कृतः वकारः अस्ति अद् तदेव गता विमौ अभवत् लोपः भवति चेत् किं भवति गता इमौ भवति
గతౌ ఇమౌ గత ఇమౌ భవతి లోపం భవతి చేత్ అత్ర అహం లోపం నా కృతవాన్ కేన గానేన భవంతః అవగచ్చంతి వా అథవా స్థగితం భవతి వా ద్రష్టుం ఈదృశ అభ్యాసం ఆవశ్యక సర్వదా ఏక మార్గేనవ న గచ్చామ పాత్రే ఔషధ కేన గానే అకారక అస్తి అతగ అత్ర ఏ భవితుం అర్హతి పాత్రే ఔషధం జనే ఉత్కంఠ అన్య సమౌ అర్పయ ఇక్షస్వ బందే ఇక్షస్వ ద్వౌ ఇమౌ ద్వా అస్తి అతః ఔ ద్వా ద్వౌ ఇమౌ ద్వా ఇమౌ వికల్పేన భవతి శిషే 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 వా శిషే దశ న భవతి శిశో శిశో శిశు ఉకార కిల శిశో గుణ శిశో ఏదస్య ఓ అవి అవ్వు భవతి వకారస్య లోపః భవత్ శిశో ఏదస్య పలే ఇచ్ఛా విష్ణు విష్ణు ఆగచ్చ ఓ విష్ణు ఆగచ్చ తస్యై ఓదనం తస్యై ఓదనం అదే తస్యా ఓదనం అత్ర తస్యా ఓదనం తస్యాహ ఓదనం ఇది నా వదతు తది భిన్న విషయ అత్ర తస్యై ఓదనం దదాతు తస్యై తస్యాహ ఓదనం అత్ర అస్తి తస్యై ఓదనం దదాతు స్పష్టం తస్యై ఓదనం తస్యా భవతి కదాచిత్ వయం కిం కుర్మః ఓ అత్ర అత్ర ముద్రణ దోషం అస్తి ప్రింటింగ్ మిస్టేక్ అహం స్థాపయామి ఇది విసర్గం స్థాపయామ తాదృశం నా కూర్వంతు కించిత్ చింతయంతు ఉత్తమం అగ్రే గచ్చామః వా అనంతరం తుగాగమ సంధి తుక్ ఆగమ తుగాగమ తుక్ మధ్య కిం అస్తి అలంత్యం ఇది కారణాత్ ఇక్ గచ్చతి లోపః భవతి ఇత్ అనంతరం ఊ అపి లోపః భవతి ఉపదేశే అచ్చన్నాసికే ఇతి కారణాత్ ఊ అపి లోపః భవతి అవశిష్ట అక్షరం ఇత్యేవ ఇత్ ఆగమ తుగాగమ ఇత్యుక్తే ఇత్ ఆగమ పాణిసూత్రం చే చే సప్తమి అథవా అతః సప్తమి పరే భవతి చేత్ అత్ర తుకాగమ భవతి ఏ సర్వం అనువత్ర కారణాత్ వయం అవగచ్చామ చే సూత్రం కేవలం చే చే వదతి పూర్వం ఉక్తమస్తి అనువత్తనం కుర్మః చేత్ పూర్వం తుగాగమ అనంతరం నిమిత్తం ఏ సర్వం అనువత్తన రీత్యా వయం పశ్యామ హ్రస్వస్య చే పరే తుగాగమ భవతి అత పూర్వం కిం అక్షరం యదా హ్రస్వస్య వదామః చేత్ స్వరమేవ అన్యవ్యంజనం భవితుం నార్హతి వ్యంజనే ఏద హ్రస్వదీర్ఘ ఇది కిమపి నాస్తి స్వరవిషయ అత చకారాత్ పూర్వం ఏక హ్రస్వస్వర భవతు తదా కిం భవతి తుకాగమ భవతి ఇత్ ఆగమ భవతి సూత్రం యద్ వదతి అనంతరం అన్యేక సూత్రమస్తి దీర్ఘాత్ పదాంతాత్ వా ఇత్యుక్తే వికల్పేన ఇదనే పూర్వం హ్రస్వ స్వరః నాస్తి దీర్ఘస్వరః అస్తి తదా వయం కిం కుర్మః తదా పాణి వదతి అత్ర తుగాగమః భవతు అథవా నా భవతు ద్వయమపి శుద్ధం వా ఇత్యుక్తే వికల్పేన వికల్పేన భవతి అస్మాకం ఇచ్ఛానుసారం భవతి కింటు పద్దాంతాత్ ఇది పదమస్తి ఇది కారణాత్ కహ అతః అపద్దాంతాత్ నిత్యం ఇతి అర్థే భవతి అతః దీర్ఘ పదాంతాత్ అస్తి చేత్ వికల్పేన తుగాగమః
दीर्घः पदे अस्ति चेत् पदान्तेन अपदान्तात् पदे भवति चेत् नित्यं नित्यं तुगागमः. इदानीं चत्वारः भवन्ति विषयः. पूर्वं पदान्ते ह्रस्वस्वरः परे चकारः तुगागमः नित्यं. पदे ह्रस्वस्वरः परे चकारः तुगागमः नित्यं. पदान्ते दीर्घस्वरः परे चकारः अत्र विकल्पेन तुगागमः. पदे दीर्घस्वरः परे चकारः तदा तुगागमः नित्यं. त्रिषु सन्दर्भेषु नित्यं तुगागमः. एकस्मिन् सन्दर्भे विकल्पेन तुगागमः. तुगागमः इदानीं पश्यतु, तुगागमध्ये इत् आगमः. इत् परे किमस्ति? चकारः अस्ति. चकारः भवति किं भवति? स्तोश्चुनाश्चुः. अतः इत् किं भवति? इच्छेव भवति. अरे भवान् किमर्थं तुगागमः इत् इत् सर्वदा नित्यं चकारात् पूर्वम् इत् कदापि न तिष्ठति. आगच्छति चेदपि अन्यसन्धिकारणात् इच्छेव भवति. किमर्थं चुकागमः इति न वदति? द्वे पाणिनिसूत्रे तुगागमः एव अस्ति. अतः प्रसिद्धः तुकागमः, तुगागमः एव. अनन्तरम् इत् अस्ति परे च अस्ति इति कारणात् इत् इच्छु भवति. अन्यसन्धिकारणात् अन्यसन्धि स्तोश्चुनाश्चु सन्ति. तादृशं वयम् अवगच्छामः. अपदान्ते वा पदान्ते वा ह्रस्वात् चे परे स्वरचकारयोः मध्ये तुक् आगमः. आगमः इत्युक्ते एक अन्य एक अक्षरम् आगच्छति. तत्र किमपि नाशः नास्ति, आदेशः न, आगमः. नित्यं नित्यम् इत्युक्ते सर्वदा इति अर्थः. अपदान्तात् दीर्घस्वरात् चे परे स्वरचकारयोः मध्ये तुगागमः नित्यम्. अपदान्तात् पदान्तात् दीर्घस्वरात् चे परे स्वरचकारयोः मध्ये तुकागमः विकल्पेन भवति. स्पष्टम्? इदानीम् उदाहरणं पश्यामः. तुक् इत् उ इत् अतः तस्य उकारस्य लोपः. इक् अपि इत् अतः तस्य ककारस्यपि लोपः. अवशिष्टः इत्येव. तुगागमः तुगागमः इति वदामः चेत् तत्र कः अर्थः? इत् आगमः इति अर्थः. ह्रस्वः परे चकारः. अनन्तरम् अत्र ह्रस्वस्वरः एकनिमित्तं, चकारः अपि एकनिमित्तम्. अन्य किमपि भवति चेत् अत्र तुगागमः नास्ति. चकारः विना केवलं प्रथमचकारः वा अन्य किमपि ककारः भवति चेत् तुगागमः नास्ति. परे द्वितीयचकारः, महाप्राणकर्कषचकारः आवश्यकः. तदा एव अत्र इत् आगमः. आगमः इत्युक्ते अतः अतः हरितवर्णे न लिखितवान्, अत्र पाटलवर्णे लिखितवान्. इत् आगमः. संस्कृतछात्रा. इत् अस्ति, आ अस्ति, परे च अस्ति. च पूर्वं किमस्ति? ह्रस्वकारः अस्ति. अतः तुगागमः नित्यम् इत्. इत् च परे अस्ति इति कारणात् स्तोश्चुनाशु कारणात् इच् अभवत्. इत् इच् अभवत्. संस्कृतछात्रा अत्र विकल्परूपमेव नास्ति. संस्कृतछात्रा. इदानीम् अत्र एकः विषयः. वयं जानीमः गम् धातु गच्छति गच्छति इति वदामः. अनन्तरं गमिष्यति वदामः. स्पष्टं? केन कारणेन गच्छ भवति? गम् कथं गच्छ अभवत्? वयं कदापि न पृष्टवन्तः. केन कारणेन? अध्यापकः उक्तवान्, मम कृतेपि शिक्षकः उक्तवान्. अरे अत्र गमिष्यति वदतु, अत्र गच्छति वदतु, अथवा गच्छति गच्छतु वदतु. गमिष्यति एव तत्र शुद्धं. धातु गम् एव. गच्छति धातु अस्ति वा? न, गम् एव धातु. इदानीं वयं पश्यामः कथं गम् गच्छ अभवत्. एतत् सूत्रकारणेन एतत् सर्वं साध्यं भवति. इदानीं
गम धातु, धातोः परे एक तिङ् प्रत्ययः आवश्यकः, तदा एव क्रियापदं भवति. इदानीं पट् अस्ति, पट् धातु परे वर्तमानकाले ति योजयति किं भवति? पठति भवतु. अरे पट् धातु परे ति अस्ति, पट्ति एव भवितव्यं किल, किन्तु पठति भवति. अस् अस्ति धातु परे ति, तदा किं भवति? अस्ति, असति न भवति किल, अस्ति भवति. पट् पठति, अस् अस्ति, अरे किम् अभवत्? कृ करोति, अनन्तरं क्रीणाति, इति भिन्नभिन्नरूपाणि. ति पूर्वं भवति, कुत्रचित् अकारः भवति, कुत्रचित् यकारः अपि भवति, चोरयति भवति, ये सर्वं केन कारणेन भवति इति चेत् मध्ये एकः विकरणप्रत्ययः, एकः प्रत्ययः अस्ति, मध्ये एकः विकर्णप्रत्ययः अस्ति. अतः विकर्णप्रत्ययकारणात् एव इदानीं कति सन्ति धातवः? द्विसहस्रधातवः सन्ति, द्विसहस्रधातवः सन्ति. तेषां विभजनं दशगणेषु कृतमस्ति. प्रथमगण, द्वितीय, द्वादिगण, द्वादिगण, जुहोस्यादिगण, तुदादिगण, गणः, चुरादिगण इति दशगणाः सन्ति. केन कारणे दशगणेषु विभजनं कृतम् इत्युक्ते एकैकरूपं भवति. ति पूर्वं कुत्रचित् आभवति, कुत्रचित् आव न भवति, अस्ति, अत्र किमपि नास्ति. अनन्तरं कुत्रचित् यकारः भवति, कुत्रचित् ओकारः भवति, सर्वं भवति. कारणं कुत्रचित् आभवति, क्रीणाति, जानाति, आभवति ति पूर्वं, सर्वं कारणं किम्? अत्र कः मिश्चिप् करोति? विकर्णप्रत्ययः मिश्चिप् करोति इति हास्यरीत्या उक्तवान्. तद् विकरणप्रत्ययः, विकरणप्रत्ययः. कारणं किम् इत्युक्ते भाषा मध्ये ईदृशव्यवहारः, ईदृशरूपाणि सन्ति. पाणिनिः किं कृतवान्? नूतनतया अहम् इदानीं संस्कृतं रचयामि वा? पाणिनेः पूर्वं संस्कृतं नासीत् वा? पाणिनेः पूर्वं संस्कृतमासीत्. शाकल्यस्य अन्य बहवः व्याकरणपण्डितान् नाम एषः स्वीकृतवान्. तत्पूर्वं तस्य कालः, तस्य कालात् पूर्वं संस्कृतमासीत् किल, एषः एकः व्याकरणपण्डितः एव. अतः सः किं कृतवान्? यानि पदानि सन्ति तेषां किञ्चित् क्रमः आनेतव्यः, अनन्तरं कीदृशं भवति तत् सर्वं किञ्चित् शिष्टं भवतु. पूर्णतया परिवर्तनं कर्तुं तस्य इच्छा एव नास्ति, तादृशमपि तस्य भावः अपि नास्ति. तद् अनन्तरं प्रिस्क्रिप्टिव् जातं. सः किं कृतवान्? डिस्क्रिप्टिव्. ओ, संस्कृतवाङ्मये ईदृशम् ईदृशम् अस्ति. अनन्तरं किञ्चित् किञ्चित् सूत्रं, सूत्रकारणेन किञ्चित् लिङ्क् कृतवान्. अत्र केन कारणेन पठति भवति, केन कारणेन अत्र अस्ति भवति, केन कारणेन करोति भवति, केन कारणेन चोरयति भवति, एतत् सर्वं सः एकं सिस्टम् आनीय एतत् सर्वं प्रथमगणे भवति, द्वितीयगणे भवति, सः आनीतवान्. किन्तु तेन किमपि नूतनपदं तेन न कृतम्. एतत् सर्वं समाजतः स्वीकृतपदानि, वर्तमाने व्यवहारे सन्ति तानि उपयुज्य सः कृतवान्. तदनन्तरं किम् अभवत्? तस्य महान् प्रभावः जातः इति कारणात् तद् डिस् प्रिस्क्रिप्टिव् जातम्. इतः परं पाणिनिना यत् उक्तं तदेव शुद्धम्, अन्यसर्वम् अशुद्धम् इति वयं कृतवन्तः. पाणिनि तस्य मनसि तादृशचिन्तनमेव न आसीत्. सः एकः थीसिस् पेपर् प्रसेण्ट् कृतवान् तावदेव संस्कृतविषये. अनन्तरं वयं किं कृतवान्? तस्य तावान् प्रभावः, ओ, इतः परम् एषः एव संस्कृतवेदः, व्याकरणभेदः इति वयम् अङ्गीकृतवन्तः. अस्तु, अतः एतत् सर्वम् अत्र शप्, अत्र पठति वर्तमानकाले शप् इति एकः प्रत्ययः, तदेव शप् मध्ये किं भवति? इष् आ इप् अवशिष्ट आ पट् आ ति पठति भवति. स्पष्टम्? इदानीं गम् धातु इग् आ इम् आ विकरणप्रत्ययः शप्, शप् मध्ये शप् इति वदामः, किन्तु अकारः किमर्थं शप् इत्युक्ते
अत्र विषयद्वयम् अस्ति, एकं पित् एकं शित्. किमर्थं द्वयम्? अत्र शप् इश् अपि अस्ति, एकं इत् अतः शित्. इप् अस्ति पित् इत् अतः पित्. पित् इत्युक्ते इप् इत् पित्. अतः शप् एकं शित् अपि अस्ति, एकं पित् अपि अस्ति. किमर्थं शित्, किमर्थं पित्? बहु विषयाः सन्ति. तस्य शैली, पाणिनिशैली, शकार इत् कथं कार्यं करोति, पकार इत् कथं कार्यं करोति, कित् कथं कार्यं करोति, ङित् कथं कार्यम्, एतन्निमित्तमेव सः आनीतवान्. अतः अतः इदानीं वयं प्रवेशं न कुर्मः, बहु गभीरविषयः. पित् किं करोति, अनन्तरं कित् किं करोति, किं न करोति, कुत्रचित् गुणप्राप्तिः भवति, कुत्रचित् गुणप्राप्तिः एव न भवति. लिखित्वा लेखितुं, लिखित्वा लेखितुम्, अन्यत्र पठित्वा पठितुं, खादित्वा खादितुं, अतः ईदृशकार्याणि भवन्ति सर्वम् अत्र. एतत् पित् अपित् कित् ईदृशविषयाः सन्ति. यदा ईदृशविषयाः सन्ति इति वयं यदा वयं शृणुमः तदा अरे तस्य ज्ञानं कियत् आसीत् इति द्रष्टुं शक्नुमः. सामान्यविषयः चिन्तितवान्, अनन्तरं यदा वयम् एकैकविषये कथं सः अग्रे नीतवान् इति पश्यामः चेत् महान् सन्तोषः भवति. अस्तु, तद् भवति भो. इदानीं गम् इग् आ म् आति एकं सूत्रमस्ति, इषु गमीयमा, इषु गमीयमां च इति. इष् गम् यम् धातुत्रयम्, अत्र षकारस्य स्थाने चकारः आदेशः, मकारस्य स्थाने चकारः आदेशः, पुनः यम् मध्ये मकारस्य स्थाने चकारः आदेशः. गम् गच्छ् भवति एतत् सूत्रकारणात्. इषु गम्य, अनन्तरं यच्छति, अनन्तरम् इच्छति. इष् एव धातु, इच्छति यच् यच्छति ददाति यच्छति. एतद् रूपम् इदानीं महान् सन्तोषः भवति. यदि एकं सूत्रं वयं पठितवन्तः, अतः पदसिद्धिः कथं भवति इति. अतः एकं सूत्रम् इषु गमीय माम्. अत्र विषयत्रयम् इष् धातु, गम् धातु, यम् धातु, तेषाम् आदेशः च इत्युक्ते आदेशः कुत्र भवति? अलन्त्यम् इति एकं सूत्रमस्ति, अतः अन्त्य अल् मध्ये एव आदेशः. अतः अन्त्य अल् किम् अस्ति अत्र? इम्. इम् मध्ये एव इच्छादेशः, गम् मध्ये इच्छादेशः न. अतः तदपि सूत्रमस्ति, कुत्र पूर्णतया भवति, कुत्र एतद् अन्तिम अक्षरे भवति, कुत्र आदौ अक्षरे भवति, सर्वं सूत्राणि सन्ति. अस्तु, इदानीम् इच् गच्छ आगतम्, इग् इच् आगतं किल, अति अद् भवतु. इदानीम् अत्र अस्माकं सूत्रं कुत्र आगच्छति? इच् अस्ति, पूर्वम् एकः अकारः अस्ति, पूर्वम् अकारः, परे चकारः अस्ति चेत् अत्र तुगागमः अस्ति. अतः ग इत् च आ द्वयोः मध्ये इत् आगतं, तुकागमः. स्पष्टं वा? गम् गम् गच्छ् जातं, ग इच् केन कारणेन मकारस्थाने चकारः इति इषु गमीयमाम् इति सूत्रकारणात् चकारः आगतः. इदानीं गच्छ्, इदानीं चकारात् पूर्वं ग ह्रस्व अकारः अस्ति, अतः मध्ये किम् आगमनं? तुगागमः, इत् आगमः, इत् परे च अस्ति, अतः इच् गच्छ्. अनन्तरं ति योजयति गच्छति, आति विकरणप्रत्ययः अस्ति, अतः गच्छति पदप्राप्. इदानीं वयं जानीमः कथं गच्छति इति प्राप्तवन्तः. अनन्तरम् इष् समानविषये, इष् प्लस् शप् प्लस् ति, इष् शप् मध्ये आ विकरणप्रत्ययः शप्, वर्तमाने शप्. अनन्तरं ति, ति तिङ् प्रत्ययः, ति पठति लिखति खादति, तिङ् प्रत्ययः, एतद् विकरणप्रत्ययः. अनन्तरम् अत्र इष् स्थाने इच् आदेशः, इषु गमीयमाम्,
च इति सूत्रकारणं केवलं धातुत्रयम् इश् अनन्तरं गम् अनन्तरं यम् यम् एव यच्छति भवति अनन्तरं इश् स्थाने च आदेशः अनन्तरं पूर्वं तुगागमः तुगागम इति इच् भवति अनन्तरम् इच् भवति इच्छति बहु सुलभं पश्यतु इच्छति पदसिद्धिः कथं वयं ज्ञातवन्तः एकैकधातूनाम् ईदृशं वयं पदसिद्धिमपि पठितुं शक्नुमः एतत् सर्वं पूरयित्वा अनन्तरं किञ्चित् तत्रापि प्रवेशं कुर्मः तदा महान् आनन्दः भवति इच्छति अनन्तरं यम् शप्ति इम् स्थाने इच् आत्वविकरणप्रत्ययः शप् अनन्तरं ती तो तिङ् प्रत्ययः इषु गमयामां च अनन्तरम् अत्र यच् तुगागमः अनन्तरं किं भवति अनन्तरं स्तोष्णाशुः यच् यच्छति ददाति यच्छति दीर्घस्वरः परे चकारः किं भवति विकल्पेन तुगागमः यदा विकल्पेन इति वदामः चेत् रूपद्वयं भवति इति अर्थः विकल्पपक्षे लक्ष्मीछाया लक्ष्मीछाया अत्र दीर्घ अस्ति अतः अत्र तुगागमः आनयामः विकल्पपक्षे तुगागमः अस्ति अथवा लक्ष्मीछाया अत्र एकरूपमस्ति लक्ष्मीछाया तुगागमः इति पुनस्तोचुनाशु कारणात् इति इच् भवति अतः अत्र लक्ष्मीछाया पदसिद्धिः अन्य विकल्प अभावपक्षे लक्ष्मीछाया दीर्घ इ अस्ति अतः अहं तुगागमः नास्ति अतः दीर्घात् पदार्थात् वा इति सूत्रकारणात् तुगागमः न भवति विकल्प अभावपक्षे लक्ष्मीछाया लक्ष्मीछाया इच् न भवति लक्ष्मीछाया इति एकरूपं लक्ष्मीछाया इति एकरूपं पर्याप्तम् अस्तु इदानीं वयं किं कुर्मः अभ्यासं कुर्मः अत्र तुगागमः सन्ति इत्युक्ते कः अर्थः किम् अस्माभिः अवगन्तव्यम् एकः चकारः आवश्यकः अत्र अन्वेषणं करणीयं जि ये अत्र एतद् सामान्यतया मध्ये भवान् पदे पृच्छति वा मध्ये दीर्घस्वरः अन्वेषणं करणीयं यदि गच्छ सर्वं मध्ये गच्छति यच्छति इच्छति सर्वं मध्ये दीर्घमध्ये न भवान् किं वदति इत्युक्ते वयं ह्रस्वपदान्ते वयं दृष्टवन्तः ह्रस्वपदे वयं दृष्टवन्तः दीर्घपदान्ते वयं दृष्टवन्तः दीर्घपदे उदाहरणं ददातु तदेव भवतः दीर्घपदे अन्वेषणं करणीयं भवान् एकं प्राजेक्ट् स्वीकरोतु यत्र कुत्रापि श्लोके ईशमस्ति वा अथवा पदसिद्धिमध्ये एतद् बहु परिचितपदं गच्छति यच्छति अहं जानामि अतः अहं स्मृतवान् अत्र आनयामः इति किन्तु तत्र तु विरलः भवितुमर्हति अहम् इदानीं न जानामि यदा अहं गच्छामि अथवा यदा प्राजेक्ट् वर्क् भवति किल अतः न सूत्रे अस्ति जि अस्ति अहं न उदाहरणम् अहम् इदानीं न जानामि इति उक्तवान् न उक्तवान् यत् नास्ति इति उदाहरणम् इदानीम् अहं न जानामि भवान् अन्वेषणं करोतु अग्रिमवर्गे वदतु किं जि दीर्घात् पदान्तात् वा ओ गा दीर्घ उत्तमं जि नो चेत् एतदेव प्रिण्टिङ्ग् मिस्टेक् भवति अनन्तरम् एतत् करोमि जि एक अस्तु उत्तमं तादृशं किमपि अत्र दोषः उट्टङ्कनदोषः इति सूचयतु करेक्ट् कृत्वा अनन्तरं प्रेषयामि अनन्तरं पर्याप्तम् इदानीं तुगागमः इत्युक्ते परे चकारः पूर्वं ह्रस्वकारः भवतु अथवा दीर्घाकारः भवतु तुगागमः तु विकल्पेनपि भवति एव ह्रस्वकारः भवतु दीर्घाकारः भवतु तुगागमः भवति चेत् किमपि कष्टं नास्ति यत्र कुत्रापि श्लोकेषु दीर्घ परे दीर्घात् परे चकारपरे मध्ये तद् दुगागमः नास्ति चेत् किमर्थं नास्ति इति न चिन्तयतु
अतः अत्र विकल्पेन नास्ति इति अस्माकम् अवगमनार्थं दीर्घः भवतु ह्रस्वः भवतु तुगागमं करोति चेत् शुद्धमेव किन्तु दीर्घमध्ये तुगागमः न इत्यपि भावः भवितुम् अर्हति किन्तु ह्रस्वः भवति चेत् न करोति चेत् दोषाय भवति न करोति चेत् दोषाय भवति तावत् ज्ञानम् आवश्यकम् अनन्तरं तुगागमः अभ्यासः वर्णछन्दः वर्णछन्दः इच् किं अत्र वर्ण ह्रस्व इति नित्यं नकच्छिन्नः सुब्रच्छविः पदवीछात्राः अत्र अस्माकं दीर्घः अस्ति इति कारणात् विकल्पेन पदवीछात्राः अपि शुद्धं पदवीछात्राः पदवीछात्राः तत्र नित्यं कार्यच्छलं कृष्णच्छत्रं त्वयाचारितम् विकल्पेन त्वयाच्छादितम् अथवा त्वयाच्छादितं मात्राच्छन्दः अथवा मात्राच्छन्दः भ्रातृछाया नित्यं केन ऋकारः ह्रस्व भ्रातृच्छाया नित्यं शाखाच्छेदः शाखाच्छेदः अथवा शाखाच्छेदः शाखाच्छेदः किं सन्देहः अस्ति वा स्वच्छायया स्वच्छायया नित्यं स्वच्छन्दं श्वेतचागः सन्धिविच्छेदनं कुर्मः चेत् श्वेतचागः पर्वते खेदः अत्र पर्वते दीर्घ दीर्घ अस्ति इति कारणात् रूपद्वयं पर्वते छेदः अथवा पर्वते छेदः दानवछाया दानवछाया रघु छिनति ह्रस्व इति कारणात् नित्यं रघु छिनति दारु इत्युक्ते वृक्षः दारु छेदनं नित्यं दारु छेदनम् व्यञ्जनसन्धिः समाप्तः व्यञ्जनसन्धिः समाप्तः इदानीं वयं कुत्र गच्छामः अत्र विसर्गसन्धिमध्ये प्रवेशः भवतु विसर्गसन्धि एका भूमिका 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 इत्युक्ते पूर्वपीठिका पूर्वपीठिका किमपि पूर्वं यत् वदामः किल आङ्ग्लभाषायां किं वदति किमपि वदति एकः किमपि विषयः अस्ति तस्य उपस्थापनं किमपि वदति किल तदेव भूमिका तस्मिन् विषये यत् वदामः तदेव भूमिका तदनन्तरमेव अत्र पुस्तकं पठामः किल पुस्तकं पठामः लघु उपस्थापनं तस्य विषये किम् इति इदानीं पुनः वयं जानीमः विसर्गसन्धि इत्युक्ते कः विसर्गस्य स्थाने आदेशः विसर्गस्य स्थाने आदेशः पुनः तत्र लोपसन्धि इत्युक्ते लोपः आदेशः अनन्तरं सत्त्वसन्धि इत्युक्ते तत्र सकारः आदेशः उत्त्वसन्धि इत्युक्ते उकारः आदेशः इति भिन्नभिन्न आदेशाः भवन्ति अत्र पञ्च आदेशाः भवन्ति पञ्च आदेशाः भवन्ति इदानीं पुनः स्वरसन्धिविषये किञ्चित् पश्यामः यदा स्वरसन्धि इति वदामः तत्र स्वरः अस्ति स्वरः एव अत्र स्थानी स्वरः स्वरः न यद् विसर्गः
విసర్గ స్వర విస స్వర సంధి నా విసర్గ సంధి విసర్గ సంధి విసర్గ ఏవ ఆదేశ కేవలం స్వర స్వర తితే విసర్గాత్ పూర్వం స్వరగతి స్వర స్వర విసర్గ సంధి స్థాని విసర్గ అస్తు యదా స్థాని విసర్గ భవతి చేత్ కేన కారణేన పంచవిధ ఆదేశాః భవంతి ఇది ఏక ప్రశ్న భవతి ఏక ఏవ అత్ర విసర్గ అస్తి విసర్గ స్థాని పంచవిధ ఆదేశాః కేన కారణేన విషయం పశ్యామః చేత్ ఏక విసర్గ అస్తి విసర్గాత్ పూర్వం కిం భవితుం అర్హతి స్వరాక్షరం అచ్చేవ భవితుం అర్హతి విసర్గాత్ పరే కిమపి ఏకాక్షరం కిమపి ఏకాక్షరం భవితుం అర్హతి స్పష్టం ఇదానీం ఏకైక విషయే ఏకైక కార్యం భవతి కథమిది ఏకవారం ఇదానీం వదామి ఇదానీం ఏక విసర్గ అస్తి విసర్గాత్ పూర్వం హ్రస్వ అకారః అస్తి విసర్గాత్ పూర్వం ఏక ఇదానీం విసర్గాత్ పూర్వం అకార ఏక అచ్ స్వరాక్షరం అదే విసర్గాపు అకారం భవతి అనంతరం ఇకారం భవతి ఆకారం భవతి ఉకారం భవతి సర్వం భవతి చేతి కిం భవతి ఇది ఏకవారం పశ్యామః అనంతరం విసర్గాత్ పరే అపి విసర్గాత్ పరే స్వరాక్షరం భవతి స్వరాక్షరం మధ్యే అపి అకార ఇకార ఉకార సర్వం భవతి అనంతరం విసర్గాత్ పరే వ్యంజనాక్షరం భవతి వ్యంజనాక్షరం మధ్యే అపి పునః మృదు వ్యంజనం వా అథవా కర్కశ వ్యంజనం వా భిన్న భిన్న కాంబినేషన్స్ భవతి తద్ అనుసృత్య అత ఆదేశక భవతి తద్ అనుసృత్య ఆదేశ పంచషు ఏక ఆదేశ భవతి పంచ ఆదేశాః సంతి పంచ ఆదేశ పంచ ఆదేశాః కేకే ఇతితే ఏక లోపః ఏక ఆదేశః అనంతరం ద్వితీయ ఆదేశః ఉత్వం ఉకారః ఏక ఆదేశః అనంతరం సత్వం సకారః ఏక ఆదేశః అన్య రేపః ఏక ఆదేశః అన్య జిహ్వామూల్య అథవా ఉపద్మానీయ ఏక ఆదేశ జిహ్వామూల్య అథవా ఉపద్మాని ఇది పంచ ఆదేశాః భవతి పంచ ఆదేశాః కదా ఏది భవతి ఇది బహు సులభమేవ బహు సులభం ఏకరీత్యా వయం అవగచ్చామః చేత్ బహు సులభం కష్ యదా ఏక మార్గ అస్తి సులభమార్గ అపి భవతి కష్టమార్గ అపి భవతి సామాన్య మాతా సులభమార్గేన గచ్చతి పుత్రః కష్టమార్గేన గచ్చతి తేషాం తాదృశం ఏక ఎక్స్ప్లోరేషన్ ఇది భవతి కిల కిమపి ఏక మార్గ అస్తి చేత్ ఇదానీం పళని మధ్యే గచ్చతి చేత్ సోపానమస్తి తద్ త్యక్త్వా ఇతస్తత క్లైమ్ కృత్వా గచ్చతి బాలానాం స్వభావః అస్తు ఇదానీం వయం పశ్యామః కీదృశ విషయాః సంతి ఇది వయం పశ్యామః ఏక ఆధార విషయ ఏక విసర్గః విసర్గాత్ పూర్వం హ్రస్వ అకారః కేవలం హ్రస్వ అకారః అనంతరం విసర్గాత్ పూర్వం ఆకారః కేవలం ఆకారః అనంతరం విసర్గాత్ పూర్వం ఇచ్ ఈ తగ ఔ పర్యంతం ఈ ఉ గణత్రయం అభవత్ అకారః ఆకారః అనంతరం ఇచ్ ఇచ్ ఇతి ఈ సర్వం అత్ర ఏక విషయం అభవత్ అనంతరం పరే అకారాత్ పరే అకారః ఏవ విసర్గాత్ విసర్గాత్ పూర్వం అకారః విసర్గాత్ పరే అపి అకారః చింతనమేకమేది ముఖం కిమపి వదతి విసర్గాత్ పూర్వం అకారః విసర్గాత్ పరే అపి అకారః విసర్గాత్ పూర్వం అకారః విసర్గాత్ పరే అకారం వినా అన్య కిమపి స్వరాక్షరం ఆపి భిన్న అత్ విసర్గాత్ పూర్వం హ్రస్వ అకారః విసర్గాత్ పరం హ్రస్వ అకారః ఏకః అనంతరం విసర్గాత్ పూర్వం హ్రస్వ అకారః విసర్గాత్ పరే అత్ వినా అన్య సర్వం ఆచ్ ఆచితి కిమపి ప్రత్యాహారం నాస్తి వయం వదామః పాణిని ప్రత్యాహారే ఆచ్ నాస్తి కింద అస్మాకం అవగమనాయ యదా మాత ఉక్తవతి ఆచ్ స్వీకుర్మః అనంతరం పూర్వం హ్రస్వ అకారః అస్తి పరే మృదు వ్యంజనం అస్తి పరే
मृदुव्यञ्जनम् अस्ति. कर्कषविषये इदानीं न गच्छामः. अत्र रूल्स् भिन्नं भवति. स्पेशम् अनन्तरम् अग्रे आगच्छामः चेत् विसर्गात् पूर्वम् आत् दीर्घ आ, विसर्गात् परे किमपि स्वराक्षरं किमपि व्यञ्जनाक्षरं. पूर्वं विसर्गात् पूर्वं दीर्घ आ, विसर्गात् परे किमपि स्वराक्षरं किमपि व्यञ्जनाक्षरं भवतु. इदानीं विसर्गात् पूर्वम् इच् इ इ उ उ किमपि एकाक्षरं भवतु, इच् भवतु. विसर्गात् परे किमपि स्वराक्षरं किमपि मृदुव्यञ्जनं किमपि मृदुव्यञ्जनं भवति चेत् भिन्नभिन्न एककार्याणि. ईदृश एकः विभागः अस्ति. कदा किं भवति इति अग्रे पश्यामः. रूपं प्रदर्शयामि. अतः अस्माभिः किं द्रष्टव्यं? केवलं विसर्गः अस्ति इति न द्रष्टव्यं. विसर्गात् पूर्वं किम् अक्षरम् अस्ति, अतः कः स्वरः अस्ति, विसर्गात् परे कः किम् अक्षरम् अस्ति द्रष्टव्यं. स्पष्टम्? इदानीं प्रवेशम्. इदानीं पूर्वं सर्वं वयं दृष्टवन्तः. किम्? अकारात् आरभ्य औपर्यन्तं विसर्गात् पूर्वं किं किं भवति इति वयं दृष्टवन्तः. अत्र केवलं गणत्रयमस्ति, अत् आत् इच् गणत्रयं. परे किं भवति? परे पुनः किं भवति? ह्रस्व अकारः, अनन्तरं आच्, अनन्तरं अश्, अश् इत्युक्ते अश् न हश्, मृदुव्यञ्जनं मृदुव्यञ्जनं हश्. दृष्टवन्तः. इदानीं विसर्गात् परे कर्कषव्यञ्जनमस्ति. इदानीं वयं सर्वं दृष्टवन्तः. मृदुव्यञ्जनमेव कवर् कृतवन्तः. कर्कव्यञ्जनमध्ये कर्कषव्यञ्जनमस्ति किल. विसर्गात् परे कर्कषव्यञ्जनमस्ति. विसर्गात् परे कर्कषव्यञ्जनमस्ति चेत् विसर्गात् पूर्वं कः स्वरः इति न द्रष्टव्यम्. एकः अस्माकं लाभः भवति. विसर्गात् परे कर्कषः भवति चेत् विसर्गात् पूर्वम् आ भवतु, आ भवतु, ई भवतु, ईमपि भवतु, चिन्ता मास्तु. एकमेव नियमः. स्पष्टम्? इदानीं विसर्गात् पूर्वं किमपि स्वराक्षरं, विसर्गात् परे एक कर्कषव्यञ्जनानि. कर्कषव्यञ्जनमध्येपि पुनः त्रिविधा. क, क विसर्गात् पूर्वं किमपि स्वराक्षरं भवतु, विसर्गात् परे क, क भवति चेत् जिह्वामूलीयः आदेशः. विसर्गात् परे प, प प्रथमप द्वितीय प भवति चेत् उपद्मानीयः, उपद्मानीयः. विसर्गात् परे एतत् त्यक्त्वा चत्वारि क, ख, प, प त्यक्त्वा अन्य किमपि कर्कषव्यञ्जनं भवति चेत् सत्वं सकारः आदेशः, सकारः आदेशः. तदनन्तरं व्यञ्जनसन्धिः भवति. सकारः आदेशः भवति, तदनन्तरं श्रुत्वसन्धिः, श्रुत्वसन्धिः सर्वं भवति, सकारः आदेशः. स्पष्टम्? एतदेव मापि. लोपः इदानीं पठामः चेत् अवगमनं सम्यक् भवति. विसर्गसन्धौ विसर्गस्य स्थाने आदेशः पञ्चप्रकारेण भवति. लोपः आदेशः, उकारः आदेशः, रेपः इत्युक्ते रकारः इति न वक्तव्यं, रेपः एव वक्तव्यं. इर्रकारः एव रेपः, इर्र आदेशः इति अर्थः. अनन्तरं सकारः आदेशः, जिह्वामूलीय उपद्मानीयः. जिह्वामूलीय भवति अथवा उपद्मानीयः भवति, पञ्च. विसर्गात् पूर्वं स्वरः एव भवति, वयं जानीमः. विसर्गात् परं किमपि अक्षरं भवितुम् अर्हति, यथा भगिनी उक्तवती. विसर्गात् पूर्वपरयोः विभिन्न अक्षरयोः संयोगात् विसर्गस्य स्थाने विभिन्न आदेशः भवति, भिन्नभिन्न आदेशाः भवन्ति. विसर्गात् पूर्वं स्वरः, विसर्गात् परे स्वरः अथवा मृदुव्यञ्जनम् एकशीर्षकं.
स्पष्टम् अत्र किं त्यक्तमस्ति कर्कशं त्यक्तं कर्कशविषये अन्यरीत्या चिन्तनमस्ति इति कारणात् तद् अनन्तरं पश्यामः पृथक् स्थापितं प्रथमभागे विसर्गात् पूर्वं स्वरः तद् स्वरः एव भवति अनन्तरं विसर्गात् परे स्वरः अथवा मृदुव्यञ्जनं कर्कषव्यञ्जनम् अत्र नास्ति अतः किं कुर्मः अकारात् परे अकारः उकारः आदेशः अकारात् परे अकारः अत् अत् अतः एव अत् इति लिखितम् अकारः इत्युक्ते कदाचित् अकारः आकारः सर्वं भवति अतः अत्र अत् लिखितम् अत् इत्युक्ते ह्रस्व अकारः अकारः परे अकारः उकारः आदेशः इत्युक्ते कुत्र आदेशः भवति विसर्गस्य अतः एव रक्तवर्णे लिखितमस्ति अकारकनिमित्तं परे अकारकनिमित्तम् अत्र बिन्दुद्वयं विसर्गः रक्तवर्णे अस्ति अतः आदेशः आदेशः इत्युक्ते अतः स्थानि न अतः स्थानि स्थानि इति कारणात् अत्र आदेशः आदेशः अत्र हरितवर्णे लिखितमस्ति उकारः आदेशः विसर्गस्य स्थाने ऊ भवति विसर्गस्य स्थाने ऊ भवति तदनन्तरं गुणगण सर्वं कार्यं भवति तद् भिन्नविषयः अनन्तरम् अत् परे अत् विना अन्य आच् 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 लोपः आदेशः विसर्गः न दृश्यते अदर्शनं लोपः अदर्शनं लोपः आच् अनन्तरं अत् ह्रस्वकारः परे मृदुव्यञ्जनं हश् एतत् सर्वं पाणिनि प्रत्याहारः हश् भवति चेत् विसर्गस्य स्थाने उकारः आदेशः उकारः आदेशः अनन्तरम् अग्रिमम् आत् आ परे विसर्गः किमपि स्वरः भवतु अथवा किमपि मृदुव्यञ्जनं भवतु तदा आदेशः लोपः आदेशः लोपः आदेशः इकारतः औपर्यन्तं किमपि स्वराक्षरम् इच् परे एकः विसर्गः किमपि स्वरः किमपि मृदुव्यञ्जनं भवति चेत् रेपः आदेशः विसर्गस्य स्थाने रेपः आदेशः इदानीं विसर्गात् पूर्वं स्वरः विसर्गात् परे कर्कषव्यञ्जनं किमपि स्वराक्षरं तत्र परे कर्कषः भवति चेत् विसर्गात् पूर्वम् अकारः वा आकारः वा इकारः वा न द्रष्टव्यं न द्रष्टव्यं किमपि भवतु अत्र विसर्गात् परे क क अस्ति चेत् विसर्गस्य स्थाने जिह्वामूलीय आदेशः यदा अहं वदामि जिह्वामूलीय आदेशः वयं कथम् अवगच्छामः अथवा कथं पठामः विसर्गस्य स्थाने जिह्वामूलीयः आदेशः आदेशः आदेशे पुनः किञ्चित् समयानन्तरं कुत्र आदेशः कुत्र स्थापनीयं ब्रह्मणं मास्तु विसर्गस्य स्थाने आदेशः विसर्गः गच्छति जिह्वामूलीयः आगच्छति अनन्तरं किमपि स्वराक्षरं परे फ फ भवति चेत् उपद्मानीयः आदेशः किमपि स्वराक्षरं परे क ख फ प चत्वारि अक्षराणि वर्जयित्वा अन्यं किमपि कर्कषव्यञ्जनम् अत्र ऊष्माणः अपि कर्कषव्यञ्जनं हकारं विहा विहाय हकारः नास्ति अतः कर्कषव्यञ्जनम् इत्युक्ते शाश स अनन्तरम् अस्माकं प्रथमस्तम्भे द्वितीयस्तम्भे तत्रापि क ख न भवति प फ न भवति भवति चेत् सकारः आदेशः सकारः आदेशः स्पष्टं भूमिका न भवति इदानीम् एकैकस्य स्थाने किञ्चित् विस्तृतरीत्या पश्यामः अनन्तरम् अभ्यासं कुर्मः चेत् इदानीं समयः अस्ति अतः उपरि न पश्यतु यदा एका सूचना भवति कोटावि अत्र पश्यति अत्र पश्यति नोदयति सर्वं किं वदति इति भवान् पर्याप्तम् अन्ये किमपि वदतु कथां कथयतु
अथवा शान्तिमन्त्रं वदतु प्रायशः तादृशसूचना मिलति यत्र अहं वर्गं चालयामि तदा यदा अस्माकं प्रशिक्षणेषु अपि कदा तेषां श्रद्धा नष्टा भवति इति वयम् अवगतं तदा किं करोमि तदा किमपि कथां कथयामि अथवा सामूहिक सर्वेषां निद्राभङ्गः भवतु भिन्नभिन्नरीत्या तत्र हेण्डल् करणीयम् इदानीं भगिनी स्वभावतया सर्वदा पश्यति कष्टकालस्य आरम्भः भवति राहुकाल एव अभ्याससमये मम कष्टकालः अस्ति अस्तु विनोदार्थम् उक्तवान् इदानीं कुत्र अभवत् वा सर्वं समाप्तः वा समाप्तः अग्रे गच्छामः भूमिका समाप्ता इदानीं बहु सुलभमेव लोपसन्धि इति अस्माभिः किमपि करणीयं लोपः भवति लोपः भवति लोपसन्धि केन काले लोपसन्धि पृथक् कृतम् इत्युक्ते भिन्नभिन्नसन्दर्भेषु लोपः भवति वयं दृष्टवन्तः किल अकारात् परे अकारं विना अन्ये किमपि आच् भवति चेत् लोपः भवति अनन्तरं ह्रस्व अकारात् परे ह्रस्व अकारात् परे दीर्घ आकारात् परे किमपि एक व्यञ्जनं भवतु मृदुव्यञ्जनम् अथवा किमपि स्वरः भवतु तदा लोपः भवति अनन्तरम् अन्यविषयः अस्ति एषः सः अत् विना किन् अन्य किमपि अक्षरं भवतु तत्र लोपः एषः सः सर्वम् अत्र आगच्छति यद् भूमिकामध्ये सर्वं वदामः तदेव व्याकरणपाठः भवति किल अतः तत्र सूचनानिमित्तं दत्तवान् एषः सः परे अत् भवति चेत् उत्वं शिवोऽहं शिवः अहं शिवोऽहं लोपः आदेशः अस्तु भवान् एकरीत्या गच्छति वयं लोपः आदेशः इति एव वयम् अवगच्छामः बहु शास्त्ररीत्या इदानीं पश्यतु प्रकृतिभावः यदा प्रकृतिभावे तिष्ठति सन्धिकार्यमेव न भवति तदा कथं प्रकृतिभावसन्धि इति वदामः वदति किल प्रकृतिभावसन्धि यदा प्रकृतिभाव इति यथावत् तिष्ठति चेत् सन्धिकार्य यथा कदा सन्धिकार्यम् इति आरम्भे किम् अस्ति यत्र परिष्कारः भवति विकारः भवति तत्रैव सन्धि विकारः नास्ति चेत् सन्धि नास्ति इति अस्ति बालकम् आह्वयति बालकम् आह्वयति अत्र सन्धि नास्ति किन्तु बालकं पृच्छति अत्र सन्धिः अस्ति केन कारणेन इयम् अनुस्वारः भवति सन्धिः अत्र पूर्वं सन्धिः नास्ति किन्तु प्रकृतिभावे अपि वयं सन्धिमध्ये आनीतवन्तः अदर्शनं लोपः पाणिनिसूत्रम् अत्र विसर्गस्य स्थाने विसर्गस्य नाशः भवति अन्य किमपि भवति चेत् आदेशः इति अर्थे वयं स्वीकुर्मः न भवतः चिन्तनेन भवतु किन्तु अत्र वयम् अवगमनार्थं लोपः आदेशः इति एव स्वीकुर्मः केन कारणेन अत्र कदाचित् कथं वदामः लोपः न तिष्ठति इति अन्य विसर्गः न भवति तद् कथं वदामः न भवान् संस्कृतेन वदतु किमपि वक्तुं संस्कृतेन वदतु अत्र भवान् यत् वदति सर्वत्र न यकारः लोपः अस्ति किं भवति भवान् यदा वदति इति कारणात् अत्र भ्रमणं न मास्तु नावगच्छति चिन्ता मास्तु अत्र यकारः आदेशः भवति इ आदेशः भवति अनन्तरं किं भवति वयं लोपशाकल्यस्य कारणात् पूर्वम् अकारः आकारः अस्ति इति कारणात् यकारस्य लोपः भवति शाकल्यस्य सूत्रकारणात् शाकल्ये अपि लिखितवान् लोपः शाकल्यस्य इति पाणिनी अपि लिखितवान् अस्ति
यदा महोदय तत्सर्वम् अहम् अत्र वक्तुं न इष्टवान् केन कारणेन बहु भ्रमणं भवति ये महोदय पठितवान् इति कारणात् सः जानाति अत्र वस्तुतया लोपः यदा वदामः तत्र किं भवति इत्युक्ते यकारः भवति यकारस्य लोपः भवति केन कारणेन पूर्वं ह्रस्व अकारः भवति अथवा दीर्घ आकारः भवति अतः अत्र लोपः निमित्तम् अस्ति इति कारणात् साकल्यस्य लोपः भवति इ एतत् सर्वम् अत्र न आवश्यकम् अतः वयं कथं स्वीकुर्मः इत्युक्ते यथा अहं वदामि यथा अस्माकं पुस्तकेषु अपि लोपः आदेशः एव अस्ति अस्माकं संस्कृतभारतीपुस्तकं भवति वा अन्यपुस्तकं यत्किमपि भवतु अत्र ईदृशमेव लिखितमस्ति बहु गभीरशास्त्ररीत्या अस्माकं स्तरे न भवतु केन कारणेन पुनः बहु विषयाः सन्ति तत्र चर्चां कर्तुम् अत्र समयः अपि नास्ति अस्तु अतः अहं भवान् स्वीकरोतु लोपः आदेशः लोपः इत्येव स्वीकरोतु भवतः इच्छा अस्ति वा न वा अत्र वर्गे स्वीकरोतु अन्य भ्रमणं भवति कथं वदामः एक विसर्गस्य नाशः भवति तत्र अन्ये किं करणीयं रेपः भवतु अथवा अन्य किमपि भवतु लोपः भवितव्यं किल अत्र यदा भवति तस्य स्थाने अन्य आगच्छति अत्र आदेशः इति अपि वयं पठितवन्तः अस्तु न आदेशः न परिष्कारः विभिन्नरीत्या भवति एकः शत्रुवत् आदेशः भवति मित्रवत् आगमः भवति अनन्तरं यथावत् प्रकृतिभावः भवति अनन्तरं लोपः भवति सर्वं भवति आदेश केन कारणेन लोपः आदेशः एव तद् केन कारणेन तस्य विसर्गस्य नाशः भवति किल विसर्गस्य नाशः भवति किन्तु सः व्याकरणरीत्या भवतु अत्र मास्तु इति ये सर्वेषां भ्रमणं भवतु अस्तु अनन्तरम् अकारः अस्वात् अकारात् परस्य विसर्गस्य अकारं वर्जयित्वा अन्येषु स्वरेषु परेषु लोपः भवति कः अर्थः ह्रस्व अत् अत् परे विसर्गः विसर्गात् परे आच् स्पष्टम् अकारं वर्जयित्वा अन्येषु स्वरेषु परेषु आच् भवति चेत् अत्र विसर्गः लोपः भवति विसर्गः ह्रस्व अत् अकारं वर्जयित्वा अन्यस्वरः आ प्लस् विसर्गलोपः अत् वर्जयित्वा अन्यस्वरः अवगच्छति वा पूर्वं ह्रस्व अकारः परे ह्रस्व अकारं विना अन्य किमपि स्वरः केन कारणेन परेपि ह्रस्व अकारं भवति चेत् अत्र उत्तमं भवति उत्तमं भवति लोपः न भवति अत्र लोपविषये वयं पठामः इति कारणात् अन्य किमपि स्वरः अपेक्षितः भवितव्यमेव नन्दिग्रामः इति नन्दिग्रामं भरतः राज्यं कृतवान् तत्रैव नन्दिग्राम अह इति अत्र किं भवति विसर्गात् पूर्वं ह्रस्व अकारः विसर्गात् परे अत् विना अन्यस्वरः अतः विसर्गस्य लोपः विसर्गस्य लोपः नन्दिग्राम इति नन्दिग्राम इति यदा पुस्तके यत्र कुत्रापि पश्यामः चेत् अत्र पुनः प्रिण्टिङ्ग् मिस्टेक् अस्ति मुद्रणदोषः अस्ति इति वयं बिन्दुद्वयं न स्थापयामः भवति किल अस्माकम् अस्ति तु लेखनी अस्ति अत्र तु नन्दिग्राम इति एव किल अतः बिन्दुद्वयं बहु कष्टेन स्थापयति न आवश्यकं शुद्धमेव नन्दिग्राम इति वैद्यः आगच्छति वैद्यः आगच्छति वैद्यः आगच्छति अत्र किं भवति पूर्वं ह्रस्वकारः परे अत् विना किमर्थम् अहं लिखितवान् इत्युक्ते अस्माकं मनसि भ्रमणं भवितुम् अर्हति ई ऊ ओके आ भवति चेत् आ एव अकारस्य एकः सवर्णः एतत् सर्वं प्रश्नः भवति किल अतः एव आनीतम् आ भवति चेदपि अत्र विसर्गस्य लोपः भवति इति कारणात् अत्र लिखितमस्ति
यदा वयम् अवगच्छामः स्पष्टतया अवगच्छामः वैद्य आगच्छति छात्रः ऊहति अन्य स्वराक्षरं छात्र ऊहति आकारात् परस्य विसर्गस्य स्वरे मृदु व्यञ्जने च परे लोपः भवति पूर्वम् आकारः भवति चेत् परे किमपि मृदु अक्षरं भवति चेत् लोपः मृदु अक्षरमिति वदामः चेत् स्वरः अपि एकं मृदु अक्षरम् अनन्तरं मृदु व्यञ्जनमपि एकं मृदु अक्षरम् आकारात् परे विसर्गात् परे किमपि मृदु अक्षरम् अथवा अन्य सर्वस्वराः मृदु अक्षराणि एव अनन्तरं कर्कषमध्ये एव कर्कष व्यञ्जनमध्ये एव कर्कष मृदु इति भागद्वयमस्ति स्वरमध्ये तादृशभागः अस्ति वा नास्ति सर्वस्वर अक्षराणि मृदु अक्षराणि एव अतः वयं किं कथम् अवगच्छामः विसर्गात् पूर्वं दीर्घ आकारः परे मृदु अक्षरं भवति चेत् विसर्गस्य लोपः भवति आ विसर्गः परे स्वरः अथवा मृदु व्यञ्जनम् आ विसर्गलोपः निमित्तं तु तिष्ठति एव अतः बालाः अत्र बालाः अत्र विसर्गस्य लोपः बाला अत्र बाला अत्र एताः उपविशन्ति एता उपविशन्ति विसर्गस्य लोपः परे किमपि अन्येक स्वराक्षरमस्ति सिंहाः गर्जन्ति इदानीं व्यञ्जनं मृदुव्यञ्जनं सिंहाः गर्जन्ति सिंहा गर्जन्ति विसर्गस्य लोपः अनन्तरं पण्डिताः राजन्ते रेपः अपि एकं मृदु पण्डिताः राजन्ते पण्डिता राजन्ते सः एषः इत्येतयोः पदयोः विसर्गस्य अकारम् अत् वर्जयित्वा अन्येषु वर्णेषु परेषु लोपः भवति यदा सकारः विसर्गात् पूर्वं सकारः अस्ति चेत् परे अकारः अस्ति वा इति पश्यतु अन्ये किमपि भवतु मृदु व्यञ्जनं भवतु अन्ये किमपि स्वरः भवतु कर्कषः भवतु सः एव सः सकारात् न सः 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 न सकारात् सः क्षम्यतां सः एषः सः एषः तद् परे अत् विहाय अन्ये किमपि अक्षरं भवतु स्वराक्षरं भवतु व्यञ्जनाक्षरं भवतु मृदु भवतु कर्कषः किमपि भवतु विसर्गस्य लोपः तदैव एषः अपि केवलं पदद्वयं सः एषः भिन्ननियमः सः एषः भिन्ननियमः अनन्तरं सः आगच्छति स आगच्छति एषः आरोहति एष आरोहति सः उत्पतति स उत्पतति एषः गायति एष गायति मृदु मृदु भवतु कर्कषः भवतु अतः अनन्तरम् इदानीम् अन्य एकम् उदाहरणमपि भवितुमर्हति सः पिबति अत्र कर्कषः अस्ति किल तदपि स पिबति अत्र गायति मृदु व्यञ्जनं तत्रापि लोपः अत्र सः पिबति कर्कषः तत्रापि लोपः अनन्तरम् अत्र आरोहति अवरोहति सर्वं स्वराक्षराणि तत्रापि लोपः केवलं सः अस्ति अहं न उक्तवान् केन कारणेन अत्र उत्तमं भवति इति कारणात् तद् न भवति अत्र एतस्मिन् लोपसन्धिमध्ये पाठः नास्ति उत्तमसन्धिमध्ये तद् पठामः अनन्तरं एषः क्रीडति एषः क्रीडति अतः सः एषः एव अन्य किमपि पदं नास्ति अकारं वर्जयित्वा स्वरात् परस्य विसर्गस्य रेपे परे लोपः भवति लोपे कृते पूर्वस्वरः दीर्घः च भवति इदानीं किं भवति इत्युक्ते एक
रेपः आदेशः भवति, विसर्गे अस्ति, विसर्गात् पूर्वम् इच् भवति चेत् कीदृशः आदेशः? रेपः आदेशः. अनन्तरं परे रकारः रेपः भवति चेत् एकः आदेशः इर्, अनन्तरं विद्यमान इर्, इर् द्वयं भवति किल, अतः एकः इर् लोपः भवति, एकः इर् लोपः भवति. तादृशं वयम् अवगच्छामः चेत् बहु सम्यक् भवति. अतः यदा परे रमेति, रचयति, रोचते, किमपि भवतु, पूर्वम् अत्र रेपः आदेशः कदा भवति? इच्छु भवति चेत्. अतः एव अकारं वर्जयित्वा, अकारं वर्जयति चेत् आवर्जयित्वा इच्छति अर्थे. कदाचित् अकारम् इत्युक्ते ह्रस्वदीर्घद्वयोः ग्रहणं भवति, कदाचित् ह्रस्वस्य एव ग्रहणं भवति. तत्सर्वं सन्दर्भ अनुसृत्य वयम् अवगच्छामः. केन कारणेन एतद् अन्यत्र सर्वत्र ई आरभ्य रेपः एव आदेशः विसर्गस्य, परे अपि एकः रेपः अस्ति, रेपद्वयं न, अतः रेपः विसर्गः लोपः भवति. अकारं वर्जयित्वा स्वरात् परस्य विसर्गस्य रेपे परे लोपः भवति, लोपे कृते पूर्वस्वरः दीर्घः च भवति. अव्ययसम्बन्धिनः अकारात् परस्य विसर्गस्य अपि रेपे परे लोपः भवति. इदानीं पुनः किमर्थम् अव्ययसम्बन्धिनः अकारः इति आनीतवान् इत्युक्ते, विसर्गः विसर्गः द्विविधा भवति. विसर्गः विसर्गः एकविषयः, विसर्गरूकारणात् विसर्गः भवति, ऋत्वम् इति एकः विषयः अस्ति. इदानीं कविः अस्ति, कविपरे अपि एकः विसर्गः अस्ति कविः, तत्र विद्यमानविसर्गः ऋत्वकारणात् विसर्गः. केवलम् इदानीं ऋत्वं सषजो रुः करि करवसानो विसर्जने सर्वं बहु सूत्राणि सन्ति, अत्र न आवश्यकम्. एतदेव अवगच्छतु, रामः अत्र रु विसर्गः रुकारणात् विसर्गः, कविः विसर्गः रुकारणात् विसर्गः, रुकारणात् विसर्गः. रु एव इर् भवति, इर् विसर्जनीय भवति, विसर्गः भवति. अन्यत् प्रातः, प्रातःकाले प्रातः, अत्रापि विसर्गः अस्ति, तत्र विद्यमान अव्ययपदे विद्यमान विसर्गः रुकारणात् न. प्रायः एक अव्ययम्, अव्ययमध्ये विद्यमानविसर्गः रुकारणात् न. अतः विसर्गः रुकारणात् विसर्गः वा रु विना विसर्गः वा इति विषयः अत्र. अतः एव कविः रटति, केन कारणेन अत्र उक्तम्? इदानीं रामः अटति इत्युक्ते अत्र किं भवति? रामः स्थाने उकारादेशः भवति, रामो अटति भवति, अनन्तरं पूर्वरूपं भवति, रामो अटति भवति. किन्तु प्रायः अटति अत्र भिन्नविषयः, तत्सर्वं वयं पश्यामः. इदानीं लोपः भवति तत्र, केन कारणेन? प्रायः मध्ये विद्यमानविसर्गः भिन्नरीत्या भवति. यदा रेपः रुकारणात् रेपः, अत्रापि इर् भवति एव, किन्तु रुकारणात् इर् न भवति. प्रायः मध्येपि विसर्गस्थाने इर्, सः इर् रुतः नागतम्. अतः विषयः अस्ति. इदानीं वयं यदा वयं पश्यामः तदा वयम् अवगच्छामः. इदानीं वयं कथम् अवगच्छामः? इच् विसर्गात् पूर्वम् इच् अस्ति चेत् रेपः आदेशः एक इर् प्राप्तः, परे अपि एक इर् अस्ति, अतः विसर्ग यदि आदेश रेपः लोपः भवति. स्पष्टं? कविः रटति, अनन्तरं कवि रटति लोपः जातः, कविः रटति. अनन्तरं किं भवति? कविः रटति द्वितीयसोपानं तद् दीर्घः भवति, कविः रटति. एकः लोपः कृतं चेत् अन्य किमपि करणीयं,
सामान्यतया रेपद्वयम् अस्ति एकः रोपः निष्कासयति चेत् अत्र काम्पन्सेट् करणीयं किल अतः काम्पन्सेशन् कथं भवति इत्युक्ते पूर्वविद्यमानस्वरः दीर्घः भवति कवि रटति रेपात् पूर्वस्वरः दीर्घः भवति कवि रटति इत्युक्ते ओ कविः कवि ओ अत्र कवि द्विवचने अस्ति रटति एकवचने अस्ति वाक्यम् अशुद्धम् इति न भवतु स्पष्टं नो चेत् वयं कं चिन्तयामः कविः तु द्विवचनम् अटति एकवचनं कथं वाक्यम् अशुद्धं न अर्थः कविः रटति एव कविः रटति अत्र रेपः आदेशः रटति इति कारणात् विसर्गस्थाने रेपः आदेशः रेपः एकरेपः अस्ति परे एकरेपः अस्ति इति कारणे एकरेपः लोपः लोपे कृते पूर्व दीर्घः भवति राजन् पदे नकारः लोपे कृते पूर्वविद्यमानस्वरः दीर्घः भवति राजा भवति राजन् राजा शास्त्रिन् शास्त्री शास्त्रीमहोदय शास्त्री शास्त्री श्रीलिङ्गपदं पुल्लिङ्गपदं गुणिन् गुणी नकारः लोपः पूर्वविद्यमान ह्रस्व इ दीर्घः भवति तादृशम् अत्र रेपः लोपः भवति तदा पूर्वविद्यमानस्वरः दीर्घः भवति स्पष्टं यद् किमर्थम् एतद् वदामि इत्युक्ते यद् अत्र न आनेतव्यमेव केन कारणेन वयं रेपादेशः न पठितवन्तः तथापि अत्र लोपः अस्ति इति कारणात् एतद् आनीतवान् अनन्तरम् अत्र मुख्यविषयः यदा वाक्ये वयं पश्यामः चेत् कविः रटति अत्र दोषः अस्ति कवि अतः रटतः इति करेक्षन् न कुर्वन्तु वयं जानीमः किल रटतः रटन्ति कवि कवयः पूर्णज्ञानमस्ति अस्तु गुरुः राजते गुरुराजते स्पष्टं पुन् गुरु दीर्घमेव किल दीर्घमेव किल ह्रस्वपूर्वमस्ति परे दीर्घमस्ति फाण्ट् यूजमेव भवति अहं किं करोमि पूर्वह्रस्व एकः कुदरवाल् अत्र किञ्चित् एतदस्ति एतत् मम कार्यं न अहम् अत्र लेखितुं न शक्नोमि एतद् उट्टङ्कनं करोमि तदेव आगच्छति अहं न इच्छामि चेत् किमपि कर्तुं गुरु राजते पुनः रमते अत्र ऋत्वकारणात् न विसर्गः ऋत्वकारणात् अत्र न आगतः अतः किं भवति अत्र अपि इर्रेव भवति तद् पूर्वं किम् अस्ति ह्रस्व अकारः अस्ति अत्र रामः ह्रस्वकारः अत्र न आनयतु तदा तु उत्तमं भवति अत्र किं भवति अत्र उत्तमं न भवति पुनः स्थाने इर् भवति केन कारणे यद् विसर्गः ऋत्वकारणात् विसर्गः न अतः अत्र उत्तमं न भवति रेपः भवति इति कारणात् रेपद्वयं रेप एकरेपः लोपः लोपे कृते पूर्वविद्यमानदीर्घः स्पष्टं पुनः रमते विषयाः सन्ति अतः एतत् सर्वं भवतः भ्रमणं न भवतु यदा व्याकरणे भिन्नभिन्न अंशाः सन्ति मस्तके गच्छति अथवा न गच्छति ईदृशविषयः अस्ति इति जानातु पर्याप्तम् अन्यसामान्यविषयः यदा रेपसन्ति यद् सर्वं करोतु किन्तु ईदृशविषयाः सन्ति इति एकः ज्ञानं भवतु कदापि वयं तस्य उपयोगं न कुर्मः वयं तु सन्धिः न कुर्मः यदा कष्टमस्ति तदा पुनः रमते इति वदामः पुनः रमते अन्य कोऽपि अपि न अवगच्छति पुनः वा पुनः न गतवती इति वदति अवधेयं विसर्गलोपे कृते पुनः निमित्तम् अस्ति भासते चेत् अस्ति इति भासते चेत् अहम् आनीतवान् भासते अस्ति इति भासते चेत् अपि स्वरसन्धिः न भवति केन कारणेन भासते इति किमर्थम् उक्तवान् इति सन्धिः निमित्तमेव नास्ति तदा अस्ति इति एकः भासः भवति भगवद्गीता
త్రైవిద్యా మాం సోమపా పూతపాప యజ్ఞైరిష్ట్వా స్వర్గతిం ప్రార్థయంతి తే పుణ్యమాసాద్య సురేంద్రలోకం అష్ణంతి దివ్యాన్ దివిదేవ భోగాన్. ఏకవారం పారాయణ కురుమోవా. త్రైవిద్యా మాం సోమపా పూతపాప యజ్ఞైరిష్ట్వా స్వర్గతిం ప్రార్థయంతి ే పుణ్యమాసాద్య సురేంద్రలోకం అశ్నంతి దివ్యాన్ దివిదేవ భోగాన్. అత్రవి పశ్యతు పా పరే విసర్గే అస్తి, తస్య లోపః న జాతః. అత్ర ఉపద్మానీయ భవతి సోమపా పూత పా పా పరే ఏక మృదు యకారః అస్తి, మృదు అత అత్ర లోపః జాతః. అనంతరం అత్ర భగవాన్ శ్రీకృష్ణ కిం వదతి, త్రైవిద్య ఏక విద్యా కిమిత్యుక్తే వేదత్రయం జానాతి త్రైవిద్య. అనంతరం సోమపాః పూతపాపాః, సోమప ఇత్యుక్తే ఏ పాశ్చాత్య జనా మధుపానం పీతవంతః ఇది సోమ ఇతే తదేవి జానంతి కిల. సోమ ఇత్యుక్తే ఇదానీం అత్ర విష్ణుమందిరం గచ్చామః చేత్ తులసీ జలం దదాతి, తులసీ జలం పిబామః తద్ మధుపానం వా. తాదృశం సోమ ఇది ఏక ఔషధి, తద్ అస్మాకం శరీరస్య శుద్ధిం కరోతి. అత సోమపానం ఇత్యుక్తే ఏక ఔషధి ప్లాంట్, తస్య జలం. ఇదానీం యదా తులసీ జలం పిబామః అన్య జలం పిబామః తాదృశ సోమపానం, కింతు తే సోమపానం ఇత్యుక్తే మధుపానం ఇది పాశ్చాత్యః చింతయతి. సోమపా తేన కారణేన పూతపాపః, పూత ఇత్యుక్తే శుద్ధం, తే శుద్ధః భవంతి, శారీరకశుద్ధి ఆత్మశుద్ధి సర్వం శుద్ధి భవతి. తాదృశాః మాం యజ్ఞై ఇష్ట్వా స్వర్గతిం ప్రార్థయంతే, మాం ప్రార్థయంతే కృష్ణం ప్రార్థయంతే, కే ప్రార్థయంతే ఏ పండితః, కీదృశ పండితః, త్రైవిద్య వేదత్రయం జానాతి సామాన్యః న వేదత్రయం జానాతి. తే కిం కుర్వంతి, సోమపానం పిబంతి, తేన కారణేన ఆత్మశుద్ధిః భవతి. అనంతరం యజ్ఞై ప్రార్థయంతే, యజ్ఞం కృత్వా, యజ్ఞం కృత్వా మాం ప్రార్థయంతే, కిం ప్రార్థయంతే, స్వర్గతిం స్వర్గం స్వర్గప్రాప్తిం ప్రార్థయంతే. ఇదానీం శ్రీకృష్ణ కిం వదతి, ఏతే ప్రార్థయంతే, కింతు కృష్ణస్య అత్ర ఇచ్ఛా నాస్తి. తే పండితః తదావి కీదృశ ప్రార్థనా భవితవ్యం ఇది తేన జానంతి, కింతు తే ప్రార్థనాం కుర్వంతి. అత సహ కిం కరోతి భగవాన్ కృష్ణ కిం వదతి, తే పుణ్యమాసాద్య సురేంద్రలోకం అశ్నంతి దివ్యాన్ దివిదేవ భోగాన్, తే ప్రార్థయంతి అహం దదామి, ప్రార్థనా ప్రార్థనాం కరోతి ఇది కారణాత్ అహం అనుగ్రహం కరోమి. తే కిం కుర్వంతి, అత్ర స్వర్గం ప్రవిశంతి. అనంతరం అన్య ఒకే విషయ అస్తి, పుణ్యమాసాద్య కేవలం ప్రార్థనా ప్రార్థనా పుణ్యకార్యం కరోతు, యదా భవంతః కృతవంతః దానం దత్తవంతః తాదృశం పుణ్య. ఇదానీం సంస్కృతశ్రవణం ఏక పుణ్యకార్యం, పుణ్యకార్యం కురువంతి, పుణ్యం ఆసాద్య పుణ్యం సంగ్రహ్య మాం ప్రార్థ్య మమ అనుగ్రహేణ తే సురేంద్రలోకం ఇంద్రలోకం గచ్చంతి ప్రథమం, అనంతరం అశ్నంతి అనశ్నంతి భోగం అనుభవంతి. కిం దివి, దివి ఇత్యుక్తే స్వర్గలోకే దివ్, దివి దివి దివ్యాన్ దేవభోగాన్ అనుభవంతి, దేవభోగాన్ సామాన్య భోగాన్ దేవభోగాన్ తే అనుభవంతి. అనంతరం అగ్రే గచ్చతి, తీర్థం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోకం విశంతి ఏవం త్రయీధర్మమనుప్రపన్నా గతాగతం కామ కామాలభంతే.
ఏకవారం పారాయణం కురుము వా. ఏతం భుక్త్వా స్వర్గలోకం విశాలం శ్రీనే పుణ్యే మధ్యలోకం విశంతి ఏవం త్రైధర్మమను ప్రపన్నా తథాగతం కామా లభంతే. అత్రవే అనుప్రపన్నాః అత్ర లోపః అస్తి. అస్మాకం విసర్గసంధి ఇదానీం దృష్టవంతా కిల పరే గ అస్తి ఇది కారణాత్ అత్ర ఏక లోపః అస్తి. అనంతరం కామకామాః పరే లకారః ఏక మృదు వ్యంజనం అస్తి ఇది కారణాత్ అత్రపి కామకామాః లభంతే. అనంతరం అనుప్రపన్నాః గతాగతం అత్ర విసర్గ లోప సంధి వయం దృష్టం. ఇదానీం కిం వదతి తేతం ఉక్త్వా ఇదానీం ప్రార్థనం కృతవంతః కృష్ణగా అపి అనుగ్రహం కృతవాన్ స్వర్గే ప్రవేశగా జాతః బహు సమ్యక్ సర్వం భోక్తవ్య విషయాన్ అనుభవంతి సుఖాన్ని అనుభవంతి హవం భవతి. తేతం ఉక్త్వా స్వర్గలోకం విశాలం కీదృశ స్వర్గలం విశాలం స్వర్గలోకం తత్ర సర్వం సంతోషం కిమపి భవతు సుఖం అనుభవంతి అనంతరం కిం భవతి చీనే పుణ్యే మర్త్యలోకం విశంతి. యావత్ పుణ్యం అస్మాభిః ఆర్జితం తావత్ దినమేవ తత్ర వాసః. ఇదానీ ఏ బహిః గచ్చంతి కిల చైనా ద్రష్టుం గచ్చామి అథవా అమెరికాం ద్రష్టుం అత్ర అధికధనం దాది ఏకవింశతి దినాని ఇంకా న్యూనం దశ దినాని కిమపి న దాది చేత కిమపి న లోపి నామ ఏవ న మాస్తు ఇది వస్తుంది. అత అత్రపి కియత్ కాల తత్ర వయం తాతుం శక్నుమా ఇత్యుక్తే కియత్ పుణ్యం అత్ర భూమో ఆర్జం. భగవాన్ శ్రీకృష్ణ పూర్వమే ఉక్తవాన్ ఎత్ ఎత్ కర్ణీయం తాతయ కరోతు కర్మభూమి తత్ర గత్వా ఇదానీ అహం బహు సుఖం అస్తి సుఖం అస్తి ఇతోపి తత్ర అహం కించిత్ పుణ్యం కరోమి అతను తత్ర అకౌంట్ మధ్య స్థాపన అత్ర ఏటీఎం అప్పు నాస్తి బ్యాంక్ అప్పు నాస్తి కిమపి నాస్తి భూలోకే సర్వం కరణీయం క్షీణే పుణ్యే భగవాన్ శ్రీకృష్ణ వదతి మత్యలోకం విశంతి పునః అత్ర ఏకక్షణమే అత్ర అనుమతి నాస్తి ఝటితి అత్ర భూమౌ పతతి అత భూమౌ ఏక శిశువు వోతి జన్మ ప్రాప్నోతి. మత్యలోకం ఎత్ అస్మాకం లోకం మత్యలోకం ఎత్ర మరణం అవతి తత్ మత్యలోకం మత్యలోకం విశంతి ఏవం త్రయీ పునః పునః సవరది సామాన్యగానే పండితాః వేదత్రయం జానంతి తాదృశాః ఏవం త్రయీ ధర్మమనుప్రపన్నాః గతాగతం కామకామా లభంతే గచ్చతి ఆగచ్చతి గచ్చతి ఆగచ్చతి. కేన కానినే ఇక ఇచ్ఛా అస్తి తత్ర అహం గచ్చామి సుఖం అనుభవామి ఇచ్ఛా అస్తి ఇది కారణాత్ ఏదద్ గతాగతం గచ్చతి అనంత మృత్యులోకం ఆగచ్చతి కష్టం అనుభవతి కిమపి పుణ్యం ఆర్జనం కరోతి పునః తత్ర గచ్చతి ఏదద్ జీవనం వా ఏదో లక్ష్యం వా నా ఇది భగవాన్ శ్రీకృష్ణ అనంతరం వదతి. ఏ సర్వం అనిత్యం అత ఈష ప్రార్థన ఉచితానా ఇది వక్తుమేవ త్రయీధర్మమనుప్రమాత పునః పునః వదతి. యదా పండితాః తాషి సామాన్యాః వయం తదేవ కుర్మః కిల అతః తదపి ఈశ్వరస్య పురతః అస్మాభిః కీదృశ ప్రార్థనా భవితవ్యం ఇతి అత్ర శ్రీకృష్ణః వదతి. కామ కామా లభంతే కామ పునః ఇచ్ఛా ఇచ్ఛా ఇచ్ఛాతి భవతి ఇచ్ఛా విషయ కామ కామాః లభంతే గమనాగమనం లభంతే. అత్ర యథా లిఖితం తథా ఇవ కర్తవ్యం. కింటు యత్ర బ్రేక్ కరోతి తత్ర సంధి విచ్ఛేదం భవతి. సురేంద్రలోకం అశ్నంతి దివ్యాం న కిమపి భవతు అత్ర అవసానం భవతి చేత్ సంధి విచ్ఛేద కరణీయః. అవసానం నాస్తి సంహిత అస్తి చేత్ అత్ర పునః న ఆనేతవ్యం సంధి యదా లిఖితం తదా ఏవ పఠనీయం. అస్తు అగ్రే గజా న మాం దుష్కృతో న మాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః
மாயையாம் அபகிருத்த ஜானாக ஆசுரம் பாவம் ஆஸ்ரிதாக. அத்ரபி ஞானாக விசர்கசிய லோபக அஸ்தி பரே கிமத ஆசுரம் அஸ்தி இது காரணத்து அத்த ஞானாக. புனக பகவான் ஸ்ரீகிருஷ்ணன் அத்த கோபம் பிரகடயதி. பூர்வஸ்லோகே சக உக்தவான் ஏ மாம் பிரார்த்தயந்தி தே சர்வே மம சமீபம் ஆகச்சந்தி சர்வே உன்னத கதிம் பிராப்னுவந்தி இது வததி. கிந்து பிரஷ்னஹ பவதி சர்வே பிராப்னுவந்தி வா இது ஏக கதா அபி அஸ்தி இதானிம் சமய நாஸ்தி இது வதாமி. சிவராத்திரி கதா மகாசிவராத்திரி கதா தாதுஷ பிரஷ்னஹ பவந்தி. இதானிம் அத்ர பகவான் ஸ்ரீகிருஷ்ணன் அபி கிம் வததி ந ந ந ந ந சர்வே ஜனஹ மம பிரதி ந ஆகச்சந்தி. அத்ர கிம் வததி துஷ்கிருதினஹ துஷ்ட காரியமேவே குர்வந்தி துஷ்ட காரியே விஷய துர் துஷ்காரியே தேசாம் சிந்தனம் அஸ்தி. மூடாக அஜானின அதமாக நர அதமாக மனுஷேஷு அதமாக ந மாம் ந பிரபத்தியந்தே மாம் ந பிராப்னுவந்தி மம சமீபேவ ந ஆகச்சந்தி. மாயையா அபகிருத்த ஞானாக தேஷாம் ஞானம் இதானம் குத்ர அஸ்தி அபகிருத்தம் அஸ்தி சோரிதம் அஸ்தி கயா மாயையா. இதனையும் அவசிஷ்ட இதனையும் கபாட்டிக்காயாம் தனம் ஆசீத் ராத்திரோ சோர ஆகத்தவான் சோரிதவான் இதனையும் ஏக நயா பைசா அபி நாஸ்தி தாசம் எத்தியபி மம ஞானம் அஸ்தி இதனையும் நாஸ்தி இது பாசத்தே. காரணம் மாயா மாயையா அபகிருத்த ஞான அபகிருத்தம் சோரித்த ஞானம் ஆசுரம் பாவமாஷ தேனகானே அசுரகா இவ வியவகாரம் குர்வந்தி தாதிஷாக மம சமீபே வேணா அகச்சந்தி. இது பகவான் ஸ்ரீகிருஷ்ணன் வதது கியத் விஷயம் ஏகவாரம் அஸ்மாபிஹி பட்டனீயமேவ. அஸ்து இதானிம் சூச்சனா பவதி அனந்தரம் சாந்தி மந்திரம் பவதி நிமிஷத்வயமேவ.